ಸರ್ ಸರ್ ಮಾಡಿ. ಓಂ ಜಾತವೇದಸೇ ಸನಭಾಮಸೋ ಮಮರಾದೇತನದಹಾತಿವೇದಃ ತನಃ ಪರ್ಷಾದಿತ ದುರ್ಗಾಣಿ ವಿಶ್ವಾನಾವಿವಸಂಧುಂ ದುರಿತಾದಗ್ನಿಃ ತಾಮಗ್ನಿವರ್ಣಾ ತಪಸಾ ಜಲಂತಿಂ ವೈರೋಚನಿಂ ಕದ್ಮಬಲೆ ಜಗಷ್ಟಾಃ ದುರ್ಗಾಂ ದೇವೀಗಂ ಶರಣಮಹಂ ಪ್ರಪದ್ಯೆ ಸುತರಸೇ ನಮಃ. ಅಗ್ನೇ ತ್ವಾಂ ಪಾರಯಾನಭ್ಯೋ ಅಸ್ಮಾನ್ ವಸ್ತಃ ವಿರಜ ದುರ್ಗಾಣಿ ವಿಶ್ವಾಃ ಓಸ್ತಪ್ರತ್ವೇ ಬಹುಲಾನವರ್ಭೇ ಭವಾತೋ ಕಾತನಯಾಗಶಂಭ್ಯೋಃ ವಿಶ್ವಾನಿನೋ ದುರ್ಗಃ ಜಾತವೇದಾ ಸಂಧುಂ ನನಾವತರಿತಾದಿಪರ್ಷೇ ಅಗ್ನೇ ಅತ್ರಿವನ್ಮನಸಾ ಗೃಣಾನೋ ಅಸ್ಮಾಕಂ ಭೋದ್ಯವಿದಾತನೂನಾಃ ತದನಾಜಕಂ ಸಹಮಾನಮುಗ್ಧಮಗ್ನಿಕಂ ಭುವೇವ ಪರಮತರಸ್ತಾಹಾತ್ ತನಃ ಪರಶಾದಧಾಂ ವಿಶ್ವಾಕ್ಷಾಮದೇಯೋದದುರಿತಾದಗ್ನಿಃ ोषनास्तहोतानव्यजतस्ते सुनांचाघ्ने अनवं प्रप्रजस्वाभ्यञ्चारोगमाविदस्वः ओदर्गष्टमैसोरचित्तं तवेन्द्रविष्णोर्नसञ्चरेमः नाकस्तपृष्टमपि संवसानोः वैष्णवीं लोकहिमाभ्यन्त आस्यागनाय विद्महे गह्यात्मार्वेमहि तन्नो दुर्गः प्रचोदयात्. नमो भगवते रुद्राय नमस्ते रुद्रमन्दावतोत ईशवे नमः नमस्ते अस्तु बन्धने बाहुभ्यां नमः याता इष शिवतवाजपं बभूवते तनुः शिवासरव्याजातवतयानुरुद्धं मृडय याते रुद्रशिवा तनूरघोरापापकाशिनीः यानुस्तनवशन्तायाकर्षन्ता विजागतेः यामिशङ्गिरिशन्तहस्ते विवर्तस्तभे शिवां गिरिप्रधां कुरुमाहे गंसेः पुरुषं जगत् शिवेन प्रसादगिरिसाक्षपदावसे पुराणः सर्वमिज्जगदक्षगं सपनासतद्यवोचादविभक्तः भगवो दैवोपसत् नदीगं सर्वाहानजं भजन्तः धर्मात्माजातदान्यः असो यस्त्वां सवर्णमुतबभ्रस्तमङ्गलः एते भागं रुद्रहादितो रक्षस्थिताः सहस्रतो वैशाखं हेडगेमहे सोजोपसर्पतिहिरीलघ्रीवरोचः दैनं गोपालसन्नः प्रसन्नसहायः तैनं विश्वाभूतानि सदृष्टोमजादिनः नमः हस्तजमः सहस्राचते विशेषवनस्तवनामः इज्जन्तनवकपत्रशल्लोमाणवाजमतः रेशन्नशेषवामोरस्वसङ्गतिः याते हेतर्मीरिष्टमहस्ते बभूवसेदनुः यया स्वाविष्पदस्तवेभ्यः परिभुजः नमस्ते अस्त्वायुधाय मृतायदुष्णवेः उपाभ्यामुदते नमो बाहुभ्यां तव तन्मने हरिते तन्महेतरस्त्वाणस्तविश्वतः ततो या इदस्तमारे अस्मन्निदेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय एकाग्निकाराय विरुद्धाय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः साम्ब परमेश्वर मृत्युञ्जय स्वाधिपताभ्यो नमः महामङ्गलहरिराजं दर्शयामि रक्षां धारयामि अमन आरती ಮಾಡ್ತೀರಾ ಜಲ್ದಿ ತೆಗಿತೀನಿ ಜಲ್ದಿ ಕೆಳಕ್ಕೆ ಇಟ್ಬಿಡು ಫಾಸ್ಟ್ ಎಲ್ಲ ಒಂದ್ಸರಿ ನಿಂತ್ಕೊಂಡ್ಬಿಡ್ರಿ. ಬ್ರಹ್ಮ ಮುರಾರಿ ಸುರಾರ್ಚಿತಲಿಂಗಂ ನಿರ್ಮಲಭಾಸಿತಶೋಭಿತಲಿಂಗಂ ಜನ್ಮಜ ದುಃಖ ವಿನಾಶನಲಿಂಗಂ ತತ್ಪ್ರಣಮಾಮಿ ಸದಾ ಶಿವಲಿಂಗಂ देवमुनिप्रभरार्चितलिङ्गं कामदहनकरुणाकरलिङ्गं रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्
देवगणार्चितसेवितलिङ्गं भावै भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् दोषसे मा वर्धन्तु वाङ्गिरहनुं धैर्वाचरित्रागतम् वादस्तमे पृथवस्तमे प्रेतिस्तमे प्रकृतिस्तमे धीतिस्तमे कृतस्तमे स्वरस्तमे शोकस्तमे रामस्तमे कृतिस्तमे ज्योतिस्तमे शुभस्तमे प्राणस्तमे मानस्तमे प्राणस्तमे सोस्तमे चित्तं च मादेतं च वाक्स्तमे वनस्तमे चक्षुस्तमे श्रोत्रं च मे रक्षस्तमे वनञ्चमे ओदस्तमे शास्तमे आयुस्तमे जनातमे आत्मातमे तनुस्तमे शर्मतमे पद्मतमे अन्धान्तमे स्वान्तमे मरुवंशतमे शरीराणतमे यष्टं च पतिपत्तं च वन्दस्तमे भामस्तमे मस्तमे अम्बस्तमे देवातमे महिमातमे परिमातमे प्रतिमातमे वर्षमातमे रामजातमे रुद्धं च मे रुद्धस्तमे सप्तं च मे शुद्धातमे जगत्तमे तनं च मे वसस्तमे जतिस्तमे दीनातमे बोधस्तमे धातं च मे दृश्यमानं च मे सुप्तं च मे सुकृतं च मे विद्धं च मे वेद्धं च मे भूतं च मे भविष्यं च मे सुगं च मे सुमदं च मरुद्धं च मरुद्धिस्तमे कत्तिं च मे कत्तिस्तमे पदिस्तमे सुमदिस्तमे सराक्बिಡಿ ಒಂದು ಜೋರಾಗಿ ಚಪ್ಪಾಳೆ ಹೊಡೆದು तत्पंचमे से हस्तमे वस्तस्तमे सस्तमे भगस्तमे त्रिविणंचमे यंताचमे धत्ताचमे क्षेमस्तमे तुदस्तमे विश्वंचमे महत्चमे संभिच्चमे ज्ञापंचमे भूस्तमे भूस्तमे सीधंचमे रयस्तमार्तंचमे अमृतंचमे यक्षंचमे रामयच्चमे जीवांचमे दीर्घाय पंचमे नमित्रंचमे भयंचमे सुगंचमे शेनंचमे भूषाचमे सजनंचमे ओम शांति शांति शांतिः सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति शांति शांतिः तच्चैहो रावणेवः गातुं मेघ्नाजा गातुं मेघपतेः दैवीहिं स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातवेशं सन्नो अस्तुद्धिपतेः शञ्जचष्पतेः ओम शांति शांति शांतिः पतनित्यो नारायणः ब्रह्मा नारायणः शिवस्तनारायणः शक्तस्तनारायणः यावापृथ्व्यस्तनारायणः कालस्तनारायणः यशस्तनारायणः ऊर्ध्वस्तनारायणः अधस्तनारायणः अन्तर्बहिस्तनारायणः नारायणके वेदकं सर्वं यद्भूतं यच्चभव्यं निष्कलो निरञ्जनो निर्विकल्पो निराख्यातशुद्धदेव एको नारायणः अद्वितीयोऽस्ति कश्चिदेवं वेद ॐ शान्तिः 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 सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः भवे भवे नाति भवे भुवस्ववान् भुवद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्धाय नमो कालाय नमो कलविकरणाय नमो बलविकरणाय नमो भराय नमो बलप्रमतनाय नमो सर्वभूतहरमनाय नमो बलोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते सर्वरूपेभ्यः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे सदाशुं शम्भवे नमः नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय एकाग्निकाराय कालाविरुद्धाय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दना दत्तो वृक्षीयमामृता स्वाहा ॐ शान्तिः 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 एवै पूर्णाहुतिः अस्तिमेधा प्रतिष्ठतिः महामृत्युञ्जय स्वामिवेता होमकर्मकर्षेण पूर्णातिमुहूर्तसमुहूर्तमस्तु सुप्रतिष्ठितमस्तु समस्तः मृत्युञ्जय स्वामी भक्तानां विदितं विशेषः एकादशः सङ्कल्पपूर्वकः मृत्युञ्जय स्वामी प्रधान होमकर्मकर्षेण समस्त मृत्युञ्जय स्वामी भक्तानां प्रीत्यर्थं सकल मनोकामनः सिद्ध्यर्थुः समस्त सन्मङ्गलानि भवन्तु ॐ शान्तिः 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 ಮಹಾಮೃತ್ಯುಂಜಯ ಸ್ವಾಮಿ ಎಲ್ಲ ಇದು ಮಿಕ್ಸ್ ಮಾಡ್ಬಿಟ್ಟು ಎಲ್ಲ ತುಂಬ ಮುಖ್ಯ ಬಂದ ಎಲ್ಲ ಹಾಕ್ಬಿಡ್ಬೇಕು
ಕಟ್ ಮಾಡಿಬಿಡ್ರಿ ಪೂರ್ಣಾಕೃತಿ ಇಲ್ಲಿ ಕಟ್ ಮಾಡಿ ಓಂ ಕರ್ಮ ಕರಶೇ ಓಂ त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमयवन्दनात् स्वाहा ॐ त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमयवन्दनात् स्वाहा त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमयवन्दनात् स्वाहा ॐ त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमयवन्दनात् स्वाहा ॐ त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमयवन्दनात् स्वाहा ओम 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 स्वामी विदानं नमः त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमयवन्दनात् स्वाहा त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमयवन्दनात् स्वाहा ओम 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 त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम्
ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ओर्वारुकदेवन्दनाकृतं श्रीमाता स्वाहा ओम स्वाहा आकर्षयनस्सा वर्तमानो निवेशनमृतं वर्तञ्च हिरण्यकेन सवितार्तेन देवो याति भुवनानि पश्य स्वाहा सूर्यग्रह देवताजन्नमः अग्निं दोतं वृणीमहे होतारं विश्वमे संस्वाहा अग्निदेवताजन्नमः तद्रुद्राप्रदेशे वीरिष्टमायातव्यासे ओदेव सन्तमुर्वे स्वाहा रुद्रदेवताजन्नमः चन्दन्खादेवता होमकर्म करिष्ये आप्याहाय सतमेतते विश्वतस्वामुष्टियं भवावादसङ्गते स्वाहा आप्याहाय सतमेतते विश्वतस्वाम संगते स्वाहा आप्याहाय स्वतमेतते विश्वतस्वामुष्टियं भवावादसङ्गते स्वाहा आप्याहाय स्वतमेतते विश्वतस्वामुष्टियं भवावादसङ्गते स्वाहा चन्दन्खादेवताजन्नमः अप्सुमे सोमो ब्रवीदन्तर्विश्वानि वेदः अग्निञ्चा विश्वशम्भं स्वाहा सोमदेवताजन्नमः गौरी सिद्धासलिनानि नक्षत्रे कवदे यपदे साजतसरे अष्टापदे बभूषे सहस्राक्षरः परमे व्योमन् स्वाहा महागौरदेवताजन्नमः
अतः मंगलदेवता होम कर्म कर्षे अग्निमूर्धादिवा कविपतिः पृथिव्या आयमपाकं रेताकं सिंहते स्वाहा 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 मंगलदेवता नमः धनुर्धराय विद्महे सर्वसिद्धेश धीमहि तन्नो भूमि प्रचोदयात् स्वाहा धनुर्धराय विद्महे सर्वसिद्धेश धीमहि तन्नो भूमि प्रचोदयात् स्वाहा ओम क्लीं क्लौं सः ओमतः चित्तपालकदेवताय स्वाहा चित्तपालकदेवता नमः बुधग्रहदेवता होम कर्म कर्षे उद्भुतस्वान्निमितजाग्रहे नमस्ता पोटे सगं तुजेतां च स्वाहा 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 रुद्रादिवता नमः इदं विष्णुविचक्रमे तेजानुदेवतं समूढमस्तपां सुरे स्वाहा इदं विष्णुविचक्रमे तेजानुदेवतं समूढमस्तपां सुरे स्वाहा महाविष्णुदेवता नमः अतः गुरुग्रादिवता होम कर्म कर्षे बृहस्पतये अतियतर्योः अर्घाहाद्यमध्यभागतमद्गणेश स्वाहा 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 गुरुग्रादिवता नमः ओम श्रीं ह्रीं श्रीवायुदेवताय स्वाहा ओम क्लीं क्लौं सः प्रजापतिदेवताय स्वाहा प्रजापतिदेवताय नमः शुक्रादिदेवता होम कर्म कर्षे ओम प्रभशुक्राय मानवे परब्रह्मं यमतिं चान्महे सुमुतं स्वाहा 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 शुक्रादिदेवता नमः अधिदेवताः इंद्रदेवता समेताः अतः पत्नीः इंद्राणदेवताय स्वाहा अधिदेवताः इंद्रदेवता समेताः अतः पत्नी इंद्राणदेवताय स्वाहा इंद्रः इंद्राणदेवता नमः अतः कर्मकारकः शनिग्रहदेवता होम कर्म कर्षे यजमानस्यवतः एकवर्षकाले अस्मिन् दिने समस्तसेवा कर्तॄणां सङ्कल्पपूर्वकः आयुषस्थाने आरोग्यस्थाने अनारोग्यकण्टकस्थाने विशेषः वानपघातकण्टकस्थाने दुर्मरणकण्टकस्थाने यजमानस्यवतः सकलसाडे सदिने गोचारपरः सर्वारिष्टः कण्टकदोषपीडापरिहारार्थं कर्मकारकः आयुष्यकारकः मृत्युकारकः अपमृत्युकारकः उद्योगकारकदेवताः शनिग्रहदेवता स्वामी होम कर्म कर्षे शन्नो देवी रविष्टया बोधोऽन्तविदः सिंहोर्विस्वन्तनः प्रजापते स्वाहा शन्नो देवी रविष्टयामो भवन्तविदहे सिंहोर्विस्वन्तनः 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 स्वाहा शनिग्रहदेवता नमः ओम प्रां प्रीं प्रंसाय यमदेवताय स्वाहा ओम प्रां प्रीं प्रंसाय यमदेवताय स्वाहा ओम शं शनेश्वराय स्वाहा ओम शं शनेश्वराय स्वाहा ओम शं शनेश्वराय स्वाहा नीलांजन समाभासं रविपुत्रमहाभुजं राजामार्ताण्ड संभोधं लंघमाण शनेश्वरं स्वाहा नीलांजन समाभासं रविपुत्रमहाभुजं राजामार्ताण्ड संभोधं तं नमामि शनेश्वरं स्वाहा भवतः शनिग्रहदेवतातः यमदेवताय नमः ओम श्रीं क्लौं सः प्रजापतिदेवताय स्वाहा प्रजापतिदेवता नमः अतः राहुग्रहदेवता होम कर्म कर्षे गजानस्ति प्रभुवधूसदावस्तकाः स्वाहा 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 राहुग्रहदेवता नमः ओम क्लीं क्लौं सः नागदेवताय स्वाहा ओम क्लीं क्लौं सः नागदेवताय स्वाहा ओम क्लीं क्लौं सः नृत्यलोकपालकदेवताय स्वाहा नृत्यलोकपालकदेवता इदं नमः यदुग्रहदेवता होम कर्म कर्षे वेतक्रण्भन्नकेतुवेः वेशो मर्यापेशे समसद्भिर्जाताय स्वाहा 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 ओमतः
ओमतः मम तिरुकुमरे निर्माणस्य देवताः ओमतः ओम क्लीं क्लौं सः चित्तविचित्रगुप्तदेवताय स्वाहा ओम क्लीं क्लौं सः चित्तविचित्रगुप्तदेवताय स्वाहा चित्तविचित्रगुप्तदेवताय नमः अतः अश्विक्पालक देवता शांति होम कर्म कर्षे इंद्राय स्वाहा ओम अग्निये स्वाहा ओम वायुवे स्वाहा ओम वरुणाय स्वाहा ओम यमाय स्वाहा ईशान लोकपालक देवताय स्वाहा ऋतु लोकपालक देवताय स्वाहा अग्नि लोकपालक देवताय स्वाहा वायु लोकपालक देवताय स्वाहा ब्रह्माय स्वाहा सरस्वती स्वाहा महाविष्णुवे स्वाहा महालक्ष्मी स्वाहा महारुद्राय स्वाहा महागौरी स्वाहा आकाश देवताय स्वाहा भूमि देवताय स्वाहा अश्विनी नक्षत्र स्वाहा धरणी नक्षत्र स्वाहा कृतिका नक्षत्र स्वाहा रोहिणी नक्षत्र स्वाहा मृगशिरा नक्षत्र स्वाहा आरुद्रा नक्षत्र स्वाहा पुनर्वसु नक्षत्र स्वाहा पुष्या नक्षत्र स्वाहा आश्लेषा नक्षत्र स्वाहा मघा नक्षत्र स्वाहा उद्वा नक्षत्र स्वाहा उत्तरा नक्षत्र स्वाहा हस्ता नक्षत्र स्वाहा विद्महलालीनाय धीमहि तन्नो अग्निः प्रचोदयात् स्वाहा ओंभोर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् वैश्वानराय विद्महलालीनाय धीमहि तन्नो अग्निः प्रचोदयात् स्वाहा अग्निगात्रदेवताय नमः अतः महागणपति होम कर्म कर्षे ओम क्लीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम क्लीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम क्लीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम क्लीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम क्लीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा महागणपतिदेवताय नमः ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा महागणपतिदेवताय नमः ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा महागणपतिदेवताय नमः ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते परवर्त सर्वजनं वशमानाय स्वाहा ओम श्रीं ह्रीं क्लीं गौं गं गणपते
परवर्त सर्वजनं ह्योषमानाय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं ह्योषमानाय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं ह्योषमानाय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं ह्योषमानाय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं ह्योषमानाय स्वाहा महागणपति देवताय नमः ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं ह्योषमानाय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं ह्योषमानाय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं ह्योषमानाय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं ह्योषमानाय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं ह्योषमानाय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं ह्योषमानाय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं ह्योषमानाय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं ह्योषमानाय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं ह्योषमानाय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं ह्योषमानाय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं ह्योषमानाय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं ह्योषमानाय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं ह्योषमानाय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं ह्योषमानाय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिः परवर्त सर्वजनं वशमानाय स्वाहा महागणपति देवता इदं नमः अतः नवग्रह देवता होम कर्म कर्षे आकर्षणे दस्ता वर्तमानो निवेशन्नमतं मर्त्यञ्चाहिरण्यकेन कल्पन्तामृतमे सामचमे सोमस्तभे यजुस्तभे दीक्षातभे तपस्तमार्तस्तभे प्रसञ्च महोरात्र्योः वृष्टाः बृहदन्नञ्जभ्येन कल्पेत अग्निस्तमे कर्मस्तमे अर्कस्तमे सूर्यस्तमे प्राणस्तमे शमेदस्तमे पृथिवी च भे अदितिस्तमे जितिस्तमे ज्योतिमे शक्परीरङ्गुलयो यज्ञेन कल्पन्तामृतमे सामचमे सोमस्तभे यजुस्तमे दीक्षातभे तपस्तमार्तस्तभे प्रसञ्च भे अहोरात्रयोः वृष्टाः बृहदतन्त्रे च विघ्नेन कल्पेत वैश्वानराज विद्महलानीरागधीमहि तन्नो अग्नि प्रचोदयात् महामृत्युञ्जय स्वाधिपताजमानस्य परिपूर्ण होम कर्म कर्षेण अग्निदेवताभ्य नमः ते सर्वोपचारिकः यान आवाहनतिथिः प्रज्वलितः प्रतिष्ठापितः अग्निदेवताभ्य नमः रुद्राचूर्णं समर्पयामि कुङ्कुमचूर्णं समर्पयामि सर्वोपचारकलङ्कणार्थे नानाविधः परिमलपुष्पाणि समर्पयामि स्वाद ಹೋಗ್ಬಿಡ್ತಾಂಬಿಡಿ ಇಲ್ಲ ಬರಲ್ಲ ಬರುತ್ತಾ ಇಲ್ಲ ಅಲ್ಲಿ ಕೂತ್ಕೊಂಡ್ಬಿಡ್ತೇವೆ ಅಲ್ಲ ಬೇಡ ಸರ್ ಅಲ್ಲ ಇಲ್ಲಿ ಹಿಂದೆ ಕೂತು ಮೂರು ಸರ್ಕಟ್ ಸ್ವಲ್ಪ ಸರ್ಕಟ್ ಎಲ್ಲರೂ ಕವರ್ ಆಗ್ತಾರೆ ಅಷ್ಟೇ ಬರ್ತಾ ಅದಲ್ಲ ಈಗ ಸೈಡ್ ಅಲ್ಲ ಹಿಂಗೆ ತೊಗೊಂಡ್ರೆ ಬರಲ್ಲ ಬರಲ್ಲ ಸರ್ ನೋಡ್ರೆ ओम भूर्भुवस्वाहा तत्सर्वरेण्यं भर्गो देवस्तदेवहि धियो न प्रचोदयात् वैश्वानराज विद्महलानीरागदेवहि तन्नो अग्नि प्रचोदयात् स्वाहा ओम शंभवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय एकाग्निकाराय कालाय वीरकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् नैवेद्यानन्तरः अम्ब परमेश्वर मृत्युञ्जय स्वाधिपताभ्यो नमः पञ्चामृतदीपं दर्शयामि ततः रक्षां धारयामि ओम सर्वमङ्गलमाङ्गल्यशिवे सर्वार्थसाधिकशरण्ये त्र्यम्बके गौरि नारायणे नमोऽस्तुते सरसिजनलगे सरोजहस्ते तपरतराञ्चगण्डमानशोभे भगवती हरिपल्लवमनोभे विपुवनभूतिकरे प्रसीदमख्यं सर आ कಡೆ ಒಂದು ಮಾಡ್ಬಿಡೋಣ जातवेदसे सुनभाव सोममरादीयदृदहाति वेदासनः परशाघ्राण विश्वानाविव सन्धं दरितादग्निः आमग्निवर्णा तपसा ज्वलन्तीं वैरोधनिं कद्मबले जदष्टाः दुर्गां देवीकं शरणमहं प्रपद्ये सुतरसरसे नमः अग्ने त्वां पारयानभ्यो अस्मान् वस्तः विरजदुर्गाण विश्वाः वस्तप्रत्ये बहुनानबर्भे भवातो गातनयागशंयोः विश्वानिनो दुर्गः जातवेदा सिन्धुं दनावतरिताचवर्षे अग्ने अस्त्रिवन्मनसा गृणानो अस्माकं भद्यवितातनूनाः तदनाकृतकं सहमानमुक्तमग्नि
विश्वामित्रा देवता दैवीका छन्दापूर्वस्वः तत्सद्वरेण मर्गो देवस्तदेमहि धियो सत्तन्तवर्तन्तवर्तेन वर्षञ्चामहे अमृतोऽपि श्रणते स्वाकामदेन स्वरामहे प्राणाय स्वा व्यानाय स्वा उदान समानाय स्वा ब्रह्मणे स्वाहा आवायतमतः महागणपतिपिता समेतः साम्ब परमेश्वरसे मृत्युञ्जय स्वादिवेता पुरसरः ओमतः माङ्गल्यकारकमहादिदेवताः श्रीललिता परमेश्वरीदेवताभ्यो नमः नैवेद्यार्थे ओमतः दग्धान्नं निवेदयामि ओमतः दग्धान्नं निवेदयामि मध्ये मद्यपानं चन्दनभोगे फलताम्बूलं सुवर्णपुष्पदक्षिणां समर्पयामि ಸರ್ ಆರತಿ ಕೊನೆ ಮಾಡ್ತಿರಲ್ಲ ಮಂಗಳ ಹೋಮ ಆದಮೇಲೆ ಮಾಡೋಣ ಅಂತ ಸರ್ ओम वनस्पतिसोत्पन्नो गन्धाढ्यगन्धवत्तमः क्रय सर्वदेवानां धूपोऽयं प्रतिगृह्यत दशाङ्गं गुग्गुलं धूपं सगन्धिं च मनोहरं कपिलाग्धसमायुक्तं धूपोऽयं प्रतिगृह्यतां साम्ब परमेश्वरमृत्युञ्जयसातः परिवारदेवताभ्यो नमः ललिता परमेश्वरदेवताभ्यो नमः जवानस्य सकुटुम्बानां सपरिवारसमेताङ्घ तुं धूपमाग्रापयामि अतः महानैवेद्यार्थे जन्म पाप संहारं मेकबिल्भं शिवार्पणं ऋषाकाबिल्लपत्रैश्चिद्रहे कोमलै शुभे शिवपूजां करिष्यामि एकबिल्भं शिवार्पणं सर्वत्रैलोक्यकर्ता च सर्वत्रैलोक्यपावनं सर्वत्रैलोक्यहर्तारं एकबिल्भं शिवार्पणं नागादिराजवलयं नागाहारेण भूषितं नागकुण्डलसंयुक्तं एकबिल्भं शिवार्पणं अक्षमालाधरं रुद्रं पार्वतीप्रियवल्लभं चन्द्रशेखरमीशानामेकबिल्भं शिवार्पणं त्रिलोचनं दशभुजं दुर्गादेहार्दधारिणं विभूतजोषितं देवं एकबिल्भं शिवार्पणं त्रिशूलधारिणं देवं नागाभरणसुन्दरं चन्द्रशेखरमीशानामेकबिल्भं शिवार्पणं गङ्गाधरं अम्बिकानाथं पणिकुण्डलमण्डितं कालकालं गिरीशं च एकबिल्भं शिवार्पणं शुद्धस्फटिकसङ्काशं श्रुतिकण्ठं कृपानिधिं सर्वेश्वरं सदा शान्तम् एकबिल्भं शिवार्पणं सच्चिदानन्दरूपं च परमानन्दमय शिवं वागीश्वरं चिदाकाशम् एकबिल्भं शिवार्पणं शिवविष्टं सहस्राक्षं दुन्दुभ्यं च निषङ्गिणं हिरण्यबाहुसेनान्यम् एकबिल्भं शिवार्पणं करुणं वामनं तारं वस्तवं चैव वास्तवं एष्टं करिष्ठं वैशन्तं एकबिल्भं शिवार्पणं हरिकेशं च नन्देशं मुत्स्रेघोषं सनातनम् अघोररूपकं कुम्भम् एकबिल्भं शिवार्पणं ऊर्वजाभरजं भ्यां सूक्ष्मादस्करनायकं नीलकण्ठं जगन्नं च एकबिल्भं शिवार्पणं सुराश्रियं विषहरं वर्मणं च वरोदनीं महासेनं महावीरम् एकबिल्भं शिवार्पणं कुमारं कुशलं कोप्यं वदान्यं च महारथम् अहन्यं च वन्यं च एकबिल्भं शिवार्पणं विषकर्णं ललाटाक्षं पञ्चवक्त्रं सदाशिवम् अशेषपापसंहारम् एकबिल्भं शिवार्पणं नीलकण्ठं जगद्वन्द्यं धीरनाथं महेश्वरं महापापहरं शम्भुम् एकबिल्भं शिवार्पणं चूडामणिकृतविदं फलहे कृतवासकिं कैलासनिलयं भीमम् एकबिल्भं शिवार्पणं कर्पूरकुन्दधवलं नरकारुणवतारकं करुणामृत सिंधुं च एकबिल्भं कर्पूरकुन्दलं नरकारुणधन करुणामृत सिंधुं च एकबिल्भं शिवार्पणं महादेवं महात्मानं भुजङ्घाधिपकङ्कणं महापापहरं देवम् एकबिल्भं शिवार्पणं भूतेशं कण्डपरशुं भामदेवं पिनाकिनं वामे शक्तिधरं श्रेष्ठम् एकबिल्भं शिवार्पणं आदिक्षरं विरूपाक्षं श्रीकण्ठं भक्तवत्सलं नीललोहितकट्वाङ्गम् एकबिल्भं शिवार्पणं कैलासवासिनं भीमं कठोरं त्रिपुरान्तकं वृषाङ्कं वृषभारूढम् एकबिल्भं शिवार्पणं सामप्रियं सर्वमयं भस्मोद्धूलितविग्रहं मृत्युञ्जयं लोकनाथम् एकबिल्भं शिवार्पणं दारिद्र्यः दुःखहरणं रविशन्धावलक्षणं मृगपाणिं चन्द्रमौळिम् एकबिल्भं शिवार्पणं सर्वलोकाभयाकारं सर्वलोकैकसाक्षिणं निर्मलं निर्गुणाकारम् एकबिल्भं शिवार्पणं सर्वतत्त्वात्मकं सम्भं सर्वतत्त्वविदूरकं सर्वतत्त्वस्वरूपं च एकबिल्भं शिवार्पणं सर्वलोकागुरुं स्थानं सर्वलोकवरप्रदं सर्वलोकैकवर्तं च एकबिल्भं शिवार्पणं मन्मथोद्धरणं चैभावो वर्गं परात्मकं कमलाप्रियपूज्यं च एकबिल्भं शिवार्पणं तेजोमयं महाभीमं उमेशं भस्मलेपनम् अवरोगविनाशं च एकबिल्भं शिवार्पणं स्वर्गापवर्गबलदं रघुनाथवरप्रदं नागराजसुताकान्तम् एकबिल्भं शिवार्पणं मञ्जीरपादयुगणाशुभलक्षणलक्षितं फणिराजविराजं च एकबिल्भं शिवार्पणम् निरामयं निराधारं निस्सङ्गं निस्पञ्चकं तेजोरूपं महानाथम् एकबिल्भं शिवार्पणं सर्वलोकैकपितरं सर्वलोकैकमातरं सर्वलोकैकनाथं च एकबिल्भं शिवार्पणं चित्राम्बरं निराभासं वृषभेश्वरवाहनं नीलग्रीवं चतुर्भक्तम् एकबिल्भं शिवार्पणं रत्नकञ्चुकरत्नेशं रत्नकुण्डलमण्डितं नवरत्नकिरीटं च एकबिल्भं शिवार्पणं दिव्यरत्नागुडीकरणं कण्ठाभरणाभूषितं नानारत्नमणिमयम् एकबिल्भं शिवार्पणं रत्नाङ्गुलिविलसत्करशाकनकप्रभं भक्तमानसगैहेन एकबिल्भं शिवार्पणं
शीतलं भाभाङ्गभागविलसत् अंबिका विलक्षण प्रियं पुण्डरीकाक्षनिका सञ्चेकबिल्भं शिवार्पणं सम्पूर्णकामदं सौख्यं भक्तेष्टबलकारणं सौभाग्यदं मितकरं एकबिल्भं शिवार्पणम् नानाशास्त्रगुणोपेतं शुभमङ्गलविग्रहं विद्याविभेदरहित एकबिल्भं शिवार्पणम् अप्रमेया गुणाधारं वेदकृद्रूपविग्रहं धर्माधर्मप्रवृत्तिं च एकबिल्भं शिवार्पणं गौरीविलासदनं जीवजीवपितामहं कल्पान्तभैरवं शुभ्रम् एकबिल्भं शिवार्पणं सुखदं सुखनाथं च दुःखदं दुःखनाशनं दुःखावतारभद्रं च एकबिल्भं शिवार्पणं सुखरूपं रूपनाशं सर्वधर्मफलप्रदम् अतीन्द्रियं महामायम् एकबिल्भं शिवार्पणं सर्वपक्षिमृगाकारं सर्वपक्षिमृगाधिपं सर्वपक्षिमृगाधारम् एकबिल्भं शिवार्पणं जीवाध्यक्षं जीववन्द्यं जीवाजीवासुरक्षकं जीवकृज्जीवहरणम् एकबिल्भं शिवार्पणं विश्वात्मानं विश्ववन्द्यं वज्रात्मानं वज्रहस्तकं वज्रेशं वज्रभूषं च एकबिल्भं शिवार्पणं कणादिकं कणाध्यक्षं प्रणयानुनाशं जितेन्द्रियं वीरभद्रम् एकबिल्भं शिवार्पणं त्र्यम्बकं वृत्तशूरं मर्षड्वर्गनाशकं दिगम्बरं शोभनाशम् एकबिल्भं शिवार्पणं कुन्देन्दुं शङ्खधवलं भगनेत्रविदज्वलं कालाग्निरुद्रं सर्वज्ञम् एकबिल्भं शिवार्पणं कम्बुग्रीवं कम्बुकण्ठं धैर्यदं धैर्यवर्धकं शार्दूलचर्मवसनम् एकबिल्भं शिवार्पणं जगदुत्पत्तिहेतुञ्च जगत्प्रलयकारणं पूर्णानन्दस्वरूपञ्च एकबिल्भं शिवार्पणं स्वर्गेशं च महातेजं पुण्यश्रवणकीर्तनं ब्रह्माण्डनायकं तारम् एकबिल्भं शिवार्पणं मन्दारमालल्यं मन्दारकस्वप्रिय बृन्दारकप्रेतरम् एकबिल्भं शिवार्पणं महेन्द्रियं महाबाहुं विश्वासपरिपूरकं सुलभं लभ्यम् एकबिल्भं शिवार्पणं बीजाधारं बीजरूपं निर्बीजं बीजवर्धितं परेशं बीजनाशं च एकबिल्भं शिवार्पणं युगाकारं युगाधीशं युगकृद्यगनाशनं परेशं बीजनाशं च एकबिल्भं शिवार्पणं धूर्जटिं पिङ्गलजटं जटामण्डलमण्डितं कर्पूरगौरं गौरीशम् एकबिल्भं शिवार्पणं सुरावासं जनावासं योगीशं योगिभङ्गवं योगीनां सिंहम् एकबिल्भं शिवार्पणम् उत्तमानत्तमतत्त्वं मन्दकासुरसूदनं भक्तकल्पद्रमं स्थाणम् एकबिल्भं शिवार्पणं विचित्रमाल्यावसनं दिव्यचन्दनचर्चितं विष्णुब्रह्मादिवन्द्यं च एकबिल्भं शिवार्पणं कुमारं पितरं देवं सीताचन्द्रक्लानिधिः ब्रह्मशत्रुजगन्मित्रम् एकबिल्भं शिवार्पणं लावण्यमधुराकारं करुणारससागरं भ्रुवोर्मध्ये सहस्रार्चिम् एकबिल्भं शिवार्पणं जटाधारं पावकक्षं वृक्षे शम्भुविनायकं कामदं सर्वदागम्य एकबिल्भं शिवार्पणं शिवं शान्तं भुवानाथं महाध्यानपरागिणं ज्ञानप्रदं कृत्तिवासम् एकबिल्भं शिवार्पणं वासुकुरुगहारञ्च लोकानुग्रहकाणं वरदाभयहस्तं च एकबिल्भं शिवार्पणं यशङ्कदारिणं वर्गं सर्वलोकैकशङ्करं शुद्धं च शाश्वतं नित्यम् एकबिल्भं शिवार्पणं शरणागतदीनात्रिपरित्राणपरागणं गम्भीरं च सत्कारम् एकबिल्भं शिवार्पणं भोक्तारं भोजनं भोजं जेतारसितमानसं करुणं कारणं ज्येष्ठम् एकबिल्भं शिवार्पणं क्षेत्रज्ञं क्षेत्रपालं च परात्रिकव्योमकेशं देवदेवम् एकबिल्भं शिवार्पणं पभग्नं करुणोपेतं शोधिष्ठं यवनाशनं हिरण्यगर्भं हेवाङ्गम् एकबिल्भं शिवार्पणं दक्षं चामुण्डजनकं मोक्षदं मोक्षनाशनं हिरण्यदं हेवरूपम् एकबिल्भं शिवार्पणं महाश्मशानोदयं प्रच्छन्नस्फटिकप्रवेदाश्वं वेदरूपं च एकबिल्भं शिवार्पणम् स्थिरं धर्ममुपानातं ब्रह्मण्यं चाश्रीं जगन्निवासं प्रथमम् एकबिल्भं शिवार्पणं रुद्राक्षमालाभरणं रुद्राक्षप्रियवत्सलं रुद्राक्षभक्तसंसोमम् एकबिल्भं शिवार्पणं पणिन्दविलसत्कण्ठं भुजङ्घाभरणप्रियं दक्षाध्वरविनाशं च एकबिल्भं शिवार्पणं नागेन्द्रविलसत्कर्ण महेन्द्रवलयावृतं मुनिबन्धमुनिश्रेष्ठ एकबिल्भं शिवार्पणं मृगेन्द्रचर्मवसनं मुनिनामेकजीवनं सर्वदेवादिपूज्यं च एकबिल्भं शिवार्पणं दिनेशं धनाधीशं अपवृत्तिविनाशनं लिङ्गमूर्तिं लिङ्गात्मं च एकबिल्भं शिवार्पणं भक्तकल्याणदं व्यस्तं वेदान् संसं कल्पनाशं च एकबिल्भं शिवार्पणं घोरपातकतामग्निं जन्मकर्णा विभजितं कपालबालाभरणम् एकबिल्भं शिवार्पणं मातङ्गचर्मवसनं विराट्रूपिधारकं विष्णुक्रान्तिमनन्तं च एकबिल्भं शिवार्पणं यज्ञकर्मपराध्यक्षं यज्ञविघ्नविनाशनं विघ्नेशं यज्ञभोक्तारम् एकबिल्भं शिवार्पणं कालाधीशं त्रिकालग्नं दुष्टनिग्रहकारकं योगिमानसपूज्यं च एकबिल्भं शिवार्पणं महोनतं महाकायं महोदर महाभुजं महावक्त्रं महावृद्धम् एकबिल्भं शिवार्पणं सुनेत्रं सलिलाटं च सर्वं भीमपराक्रमं महेश्वरं जीवतरम् एकबिल्भं शिवार्पणं समस्तजगदाधारं समस्तगुणसागरं सत्यं सत्यगुणोपेतम् एकबिल्भं शिवार्पणं भागे कृष्णः चतुर्दश पूजार्थं जगद्गुरो दुर्लभं सर्वदेवानाम् एकबिल्भं शिवार्पणं तत्रापि दुर्लभमन्ये नमो मा सिन्धुवासरे प्रदोषकाले पूजां च एकबिल्भं शिवार्पणं सारिग्रामेषु प्राणं तडागशतकोपयोः कोटिकन्यामहादानम् एकबिल्भं शिवार्पणं दर्शनं बिल्वरक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्भं शिवार्पणं तुलसीबिल्बं निर्गुण्डीजं भीरामलकं तथा अघोरपाप
संहारमेकबिल्भं शिवार्पणम् अखण्डबिल्लपत्रैस्तपूजयनन्दिकेश्वरः उच्यते सर्वपापेभ्यः एकबिल्भं शिवार्पणं सालङ्कृता शतावृत्ताः कन्याकोटिसहस्रकं साम्राज्यपृथिवीनाथं चैकबिल्भं शिवार्पणं दशकोटितुरङ्घानम् अश्वमेधसहस्रकं सोमयागसहस्रं चैकबिल्भं शिवार्पणं चतुर्वेदसहस्राणि भारतादिपुराणकं साम्राज्यपृथिवीनाथं चैकबिल्भं शिवार्पणं सर्वरत्नमयं मेरुं काञ्चनं दिव्यचन्दनं तुलाभारं शतावर्तम् एकबिल्भं शिवार्पणम् अष्टोत्तरशतं बिल्भं योस्तेतिङ्गमस्तकैः अथर्वोकं पठयत्यस्तु एकबिल्भं शिवार्पणं काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्भं शिवार्पणम् अष्टोत्तरशतश्लोके स्तोत्रादेपुत्रसन्ध्यं मोक्षमाप्नोति एकबिल्भं शिवार्पणं दन्त्यकोटिसहस्राणि भूहिरण्यसहस्रकं सर्वक्ततमयं पुण्यम् एकबिल्भं शिवार्पणं पुत्रपौत्रादिकं भोगम् अन्तेषा शिवसायुज्यम् एकबिल्भं शिवार्पणम् विप्रकोटिसहस्राणवित्तदानस्यत्फलं तत्फलं प्राप्नुया सत्यम् एकबिल्भं शिवार्पणं त्वन्धामकेतन तद्वत् तव पादं वयप्पवेद जीवन्मुक्तो भवे नित्यम् एकबिल्भं शिवार्पणम् अनेकदानपरदम् अनन्तसत्कृतार्थं तीर्थयात्राखिलं पुण्यम् एकबिल्भं शिवार्पणं त्वं महापाले सर्वत्र पदध्यानकदन्तमः पवनं शाकरनित्यम् एकबिल्भं शिवार्पणम् एककाले पड नित्यं सर्वशत्रुः निवारणं विकाले च पड नित्यम् एकबिल्भं शिवार्पणं त्रिकाले च पड नित्यं मनोवाञ्छफलप्रदम् अजित्कारसिद्धिं च लभते न संशयः एककाले द्विकालं भातकालं पटे नरः लक्ष्मी प्राप्ति शिवावासः शिवेन स मोदते ಒಂದು ಪಕ್ಷ ತಗೊಂಬಿಡಿ ಸರ್ ಒಂದು ಪಕ್ಷ ಹಾಕಿ ಕೈ ಮುಖ ಮಾಡಿ ಓಮತಃ ಕೋಟಿ ಜನ್ಮ ಕೃತಂ ಪಾಪಂ ಅರ್ಚನೇನ ವಿನಶ್ಯತಿ ओमतः कोटिजन्म कृतं पापं अर्चनेन विनश्यतिः सप्तजन्मं कृतं पापं श्रवणेन विनश्यतिः जन्मान्तकृतं पापं पठनेन विनश्यति अजन्मादिकृतं पापं दर्शनेन विनश्यतिः दिवारात्रा कृतं पापं पठनेन विनश्यतिः क्षणे क्षणे कृतं पापं स्मरणेन विनश्यति पुस्तकं धारयद्देः आरोग्यं भयनाशनं निधनपतके नमः निधनपतान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः ओं भवाय नमः भवलिङ्गाय नमः शर्वाय नमः सर्वलिङ्गाय नमः ओं शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः यजमानस्य सम्ब परमेश्वर मृत्युञ्जय स्वादिवताय नमः बिल्वाष्टोत्तरः शतनामावळि पूजं सम्पूर्णं श्रीकृष्णार्पणमस्तु ओं शान्तिः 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 अपलापुष्पजास्तपुष्पणैः बृहस्पति प्रसोतास्तानुमुञ्चन्त्वगम्हासः तड ओम यापलनीर्यापलापुष्पजास्तपुष्पणैः बृहस्पति प्रसोतास्तारो वञ्चन्तकम्मसः साम्ब परमेश्वर मृत्युञ्जय स्वादिवताभ्यो नमः नारीकेलफलोदकस्नानं समर्पयामि ध्रुवन्ते राजापरणो ध्रुवन्ते वो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्रश्चराष्टन्धारवितान् ध्रुवं देवीं वाचामजनघन्त देवास्त्वं विश्वरोहोपाः वशवोः वदन्ति सानोह मन्द्रेशमूर्जं दुहाः वदे निर्वागस्वाहा नभदश्चैतुः कनिकृतज्जनुषं बभ्रुवाणीयतर्वाच मरिते वनावं सुमङ्गलस्तसकुने भवासिमात्मा काचिदविभा विश्वाविदः यशस्कारं बलवन्तं प्रभुत्वं तमेव राजाधिपतिर्बभूवः सङ्कीर्णनाः काश्यपतिर्नराणाः सुमङ्गल्यं सततं दीर्घमायुः संसृष्टं धनामुभयं समाहूतमस्मभ्यं दत्तामरुणस्य वन्युः विजन्तताः न वृथाय शत्रावः पराजितासो अपनिराजन्त श्रीमद्वृष्टङ्गनष्टादिगुणकुरतमः श्रीमदानन्दतीर्थत्रैलोक्याचार्यपादो जलजलजलतस्पान्तो स्पान्वनन्तुः वाचाम्यत्तप्रणेत्रे त्रिभुवनमयिता शारदा शारदिन्धो जस्ताबद्धश्रितश्री धवलतकगभप्रेमवारम्बवारः उत्कण्ठात्कुण्ठत्कोलः हलजवीताजस्तजयभानुरुद्धः प्रार्थनाद्भग्गानदूतं यतमतसुमनो मोणिरत्नावळीः भक्तुग्रेगावगाढत्प्रकटनसगडत्कारसङ्घर्षमाणः प्रान्तप्राघ्राङ्गपीठो सति कनकरशापिञ्जरारञ्जिताशाः जन्मादिभ्यादिपादि प्रत्यतिविरह प्रापकाणां गुणाढ भग्न्याणामर्पकाणं चिरमुचितचिदानन्दसन्दोहदानः एतेषां मेषदोषां प्रमुषितमनसं देशनं दोषकाणां दैत्यानां मार्तिमन्दैः तमसि विदततां संस्तवेनाश्वशक्तः अश्वाभिष्कर्तुकामं कलिमलकलशस्मिन् जने ज्ञानमार्गं बुन्ध्यं चन्देन्दरुद्रः त्रिपुणिपणिमयो नायकाद्यैरिहाद्यः तद्वाक्यं मन्त्रः सिद्धिं कृमतकृतपदो मारतस्यावतारं पातारं पारमेष्टं पदमपै पदाप्राप्तरापन्नपं समुद्यद्विद्युत्प्रचण्डं निजरुचनकरो व्याप्तलोकावकाशो बिभ्रद्भीमोपजह्य बुद्धिजनकराभाङ्गदाढ्यप्रकाण्डैः वीर्योधारङ्गताग्रयाः मयिमय सुमतिं भागिदेवो दध्यादध्याद्भग्नाननेतः यदि वरमयितो भूमिभूषामणिर्मयिः संसारोत्तापनित्यो पशामदसदयास्तेहः सम्बभूरावृद्ध्यद्विध्यानपद्योः इतिमणिकिरणश्रेणिसम्पूरिताशः श्रीवत्साङ्कादिवासः चितातरलश्रीमदानतीर्थाक्षैराभोदर्विविन्दध्वपतनविपतं भूरिमे भूतिहेतुः
ऊर्ध्वन्ने शौञ्जलर्मे दृढतरमिह ते बद्धते बन्धपाशे क्षेत्रे धात्रे सुखानां भजति भवै भविष्यद्भिधात्रे तु पत्रे अत्यन्तं सन्ततं प्रतिशपदेगे हन्त सन्तापवाचम् अस्माकं भक्तिमेक भगवत वददेवादपश्चातवायोः साभ्रोष्णाभीशुभ्रः प्रभवेन वो भूरिभुवृद्भिः भूते राजस्तद्भोरभोडं भवनमपि ओपेति बभ्रे बभूवे येन ब्रो विभ्रमस्ते भ्रमयति शुभृशं बभ्रद्भ्रताशां रातिर्भेदाववासः स्तुतिभयमपि भोर्भक्षतो वाचभिक्षोन् एवं भावं भजन्ते सुरमकसजना रातन्ते तुदीयं वासन्ते वासुरैस्ते सह चलचलस्तामरैश्चारवेशः वैकुण्ठे कण्ठलग्नः सरसजविलसत्कालतारुण्यलीला लावण्यापूर्णकान्तः रजबरसलवस्ते सम्मोहसान्द्र आनन्दामन्दमन्दः ददते मर्तः कुन्दमन्धारन्ध्या वर्तामोधा ददान मृदुपदमगीतके सुन्दैण वन्दैरावन्ते वक्तं दैमगदन्वैवेन मुकुन्धे वन्दरे स्विन्द अविरतमदियन्मोदिनां देवदेवः दार्ति ಮಾಡ್ಬಿಟ್ರೆ ಅದನ್ನ ತೋಡ್ರಿ ಅದೇ ತೋಡ್ರಿ ಸರ್ ಹಚ್ಕೊಡ್ರಿ ಮಂಜು शंभवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकाराय काराग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन् महादेवाय नमः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पूर्वार्कलेवन्दन तत्तोर्मुक्तियवामृतात् अम्बपरमेश्वरमृत्युञ्जयस्वामिवताभ्यो नमः ओमदा सर्वोपचारिकाभिषेकस्नानानन्तरः पञ्चादीपं दर्शयामि रक्षान् धारयामि पवन्नाथा पवनप्पामशामृत्तपष्टाकर्षणीः ईश्वरीकं सर्वभूतानं ताभिहोपत्रयश्रियं काण्डाः कणप्ररोहन्त्य परशः पारेहने एवानो दुर्यप्रदरणसहस्रिणस्तेन च अश्वत्थेवोनिषदनं पर्णेवोः वसत्कृताः गोवाजः इत्कीलासतः यत्सनवतः पौरुषं व्याफलनिर्ह्यापना पुष्पजास्तपुष्पणीः बृहस्पतिप्रसूतास्थानपञ्चन्त्वकं मासः गन्ध कृष्ण कुङ्कुम ओम हाँ खाक विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्धूतवृद्धावो भूतात्मा भूतमावनः उदात्मा परमात्मा च मुक्तानाहं परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षरेव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहबभुः श्रीभान् केशवः पुरुषोत्तमः सर्वशिवस्ताणद्भूतादिनिरव्ययः अम्बवो वामनो भर्ता प्रभुवः प्रभुरीश्वरः विजम्भो शम्भुरादित्या पुष्कराक्षो महस्वनः अनादिनिधनो धातविदाता धातुरुत्तमप्रमेयो ऋषिकेशः पद्मनाभो वरप्रभुः विश्वकर्मा मनस्तस्त्वस्तविष्टस्तविरो ध्रुवः अग्राज शाश्वतः कृष्णो लोहिताक्ष प्रतद्धनः प्रभूतश्रीगुब्धावः पवित्रं मङ्गलं परम् ईशानप्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे दन्धे मेधावी विक्रमक्रमः अनुत्तमोदरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशशरणं शर्मा विश्वरेता प्रजाभवः अहत्संवत्सरो भ्यारा प्रत्ययः सर्वदर्शनः अधस्सर्वेश्वरः सिद्धा सिद्धिः सर्वादिरच्युतः ऋषाकपिरवेहात्मा सर्वयोगविनिश्रुतः वसुर्वसुमना सत्यासमात्मा संवितः समः अमोघः पुण्डरीकाक्षो ऋषकर्मा वृषाकृतिः रुद्रो बहुशिरावभ्रो विश्वजोनिः जतिस्रवाः अमृतः शाश्वतः स्थाणुर्वरारोहो महातवाः सर्वगः सर्वविद्वान् विश्वक्सेनो जनार्दनः यतो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षस्वराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहा चतुर्दंश चतुर्भुजः रातिष्ठर्भोजनं भोक्ता सहिष्णु जगदादिजः अनगो विजयो चेतः विश्वयोनिपदर्वसुः उपेन्द्रो वामनः प्रांशुरमोघसचरोचितः अतीन्द्रियः सङ्ग्रहः सर्गो यथात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामाजो महत्साहो महाबलः महाबुद्धिः महावीर्यो महाशक्तिः महादतिः अनिर्देशवपु श्रीमानमे यात्मः महादिदृक् महेश्वासो महे भर्तस्य निवासदागतिः अनिरुद्धस्वरानन्दो गोविन्दो गोवितापतिः हरिचिद्दमनोहंसा सुपर्णोपजगोत्तमः हिरण्यनाभसुतपा पद्मनाभः प्रजापतिः अमृतः सर्वदक्षिंहा सन्धाता सन्धिमानस्य
सुरस्थिरः अजो दुर्मर्षणः शास्तः विस्तृतात्मसुरारिः गुरुर्गुरुतमो दाम सत्यसत्यपराक्रमः निमिषो निमिषसग्भे वातस्पतिरुदारदेः अग्रणे ग्रामणे सेभाज्यायो नेता सवीरणः सहस्रमूर्धा विश्वासः सहस्राक्ष सहस्रपाद आवर्तनो निवृत्तात्मा संवृतः संप्रवर्धनः अहत् संहर्तको वन्द्यनिलोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृग्विश्वभग्विभुः सत्कर्ता सत्कजः साधुर्जन्नुर्नारायणोदरः असङ्ख्येयो प्रमेयात्मविशिष्टशिष्टकृच्छतिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदसिद्ध विश्वरूपेभ्यस्तमो नमो नमः महद्भ्यः कुलकेभ्यस्तमो नमो नमः सेभ्यस्तमो नमो नमः अतेभ्यस्तमो नमो नमः सेनाभ्यसेनानिभ्यस्तमो नमो नमः क्षुद्रभ्यः सङ्गहेतुभ्यस्तमो नमो नमः तेक्षभ्यर्धकारेभ्यस्तमो नमो नमः पुराणेभ्यकर्माणेभ्यस्तमो नमो नमः वञ्चिष्टेभ्यर्षाभ्यस्तमो नमो नमः निशकृद्वादन्ताभ्यस्तमो नमो नमः हृदयभ्यशनिभ्यस्तमो नमो नमः शुभ्यः शमतिभ्यस्तमो नमः नमो भवाय च रुद्राय च नमः शर्वाय च वशपदगे च नमो नीरग्रीवाय च शितिकण्ठाय च नमः कपद्गरे च वित्तकेशाय नमः सहस्राक्षाय च यथा धन्मने च नमः गिरीशाय विविष्टाय यदा न सर्वनित्यगदिक्षणं प्रवनासद अद्य वोचादिवस्तहं नमो दैवोऽभिषिक अकीकं स सर्वाः निशं भयन्त सर्वाः स्वागताः असो यस्तां भवन्नवतमप्रस्वरः ये मानवृत्रः विश्वरक्षिताः अत्तत्तस्तः दशाहाकुलं पुरुष एवेदकं सर्वं यद्भूतं यच्चभव्यं उतामृतत्वस्तेषालिदन्धेरातिरोहते एतावानस्तमखिवां मतो जाजाघंक्षपोरोषः पादोऽस्य विश्वाभूतानि त्रिपादस्य मृतं दिविः त्रिपादोर्ध्वति यत्पुरुषः पादोस्तेह भवात्मनः ततो विश्वं व्यक्रामतशासनारशनेभिः तस्माद्भिराडजागतविराजो अधिपौरोषः दजातो अत्यारिच्यतः पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषाः देवायज्ञवदन्वत वसंतो वस्त सीधाज्यं ग्रीष्मखेद्भः शरद्भिः सप्ता बने ओवर बने सप्तास्यासन् परिदयः त्रिसप्तसमितकृताः देवायद्धग्नं तन्वराः अबद्धन् पुरुषं वशं तं भ्यग्नं परेश प्रोक्षन् पुरुषं जातमग्नतः तेन देवा यजन्तः साध्या ऋषयस्तिः तस्मादग्नाः सर्वतः संवृतं प्रशताजं वशोगं सागं सक्रे वाजभ्यान् आरण्यान् ग्राम्यास्तिः तस्मादग्नाः सर्वतः अर्जस्सामानजग्निरेः चन्दागं स जग्निरे तस्माः जजस्तस्मादजायतः तस्मादश्वाजायन्त एके चोभयादतः गावोह जग्निरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यादधुः कथिता विकल्पयन् मुखं किमस्य कौ बाहु कामो रूपादावुच्येते ब्राह्मणो हस्तमुखमासीद् बाहो राजन्यकृताः ऊरो ततस्य द्वैसः पद्भ्यां शूद्रो अजायतः चन्द्रमा मनसो जातः चक्षो सूर्यो अजायतः बने ओवर बने मुखादिन्द्रस्ताग्निस्तप्राणध्वरजातः नाभ्या असदन्तरिक्षं चैष्णोदौ समवर्ततः पद्भ्या भूमिदिशस्तोत्राः तथा लोका गन्नकल्पयन् वेदाहवेतं पुरुषं महन्तं आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचिद्यते ध्यानामानि गत्वा विपदान्यतास्ते धाता पुरस्ताद्यमदाजहार शक्रप्रविद्वान् प्रतिशस्त्रशस्त्रतमेवं विद्वानामृतेः भवति अन्यपन्थायनायुधते यज्ञेन यज्ञमयजन्तु देवाः तानि धर्माणि प्रथमान्यासन् ये गणाकं महिमान् शतन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्भुतसम्भूता पृथिवीरसाश्च विश्वकर्मणा समूर्धताति तत्सत्पुष्पाः विदतद्रूपमितत्पुरुषस्य विश्वमाचारमग्रेः एदाहमेतं पुरुषं वहन्तं आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानामृतेः भवति नान्यपन्थ विद्यते यनाय प्रजापतिस्सरति गर्भे अन्त अजायमानो बहुधा विजायते तस्तदीरा प्रजानन्ति योनिं मरीचीनां पदविच्छन्ति वेदसः यो देवेभ्यो तपतिः यो देवानाहं पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्महे ऋषब्राह्म्यं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैभं ब्राह्मणो विद्यातस्य देवा आशन्वशे लीशते लक्ष्मी च पत्नो अहोरात्रे पार्श्वे नक्षत्राणि वा रूपं अश्विनो व्यात्तं विष्टं मनिषाढ आमं मनिषाढ सर्वं मनिषाढ तच्चैहोरावृणीमहे गातुं यज्ञाजा गातुं यज्ञवतः दैवेहिं स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातवेशं चन्नो अस्तद्धिपतेः शञ्जदुष्पदे ॐ शान्तिः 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 बोम अत पुरुषो हवै नारायणो कामयत प्रजा ससृजेयेति नारायणाः प्राणो जागते मनस्सर्वेन्द्रियाणि च गम्भाजर्ज्योतिरापपृथिवी विश्वस्य धारिणी नारायणाः ब्रह्मा जागते नारायण इन्द्रो जागते नारायण प्रजापतये प्रजायन्तेः नारायणा द्वादशाधित्तरुद्रवसः सर्वाणि च चन्दागंसि नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते अतः नारायणे प्रलीयन्ते
ಓಂ ಮತನಿತ್ಯೋ ನಾರಾಯಣಃ ಬ್ರಹ್ಮ ನಾರಾಯಣಃ ಶಿವಸ್ತನಾರಾಯಣಃ ಶಕ್ರಸ್ತನಾರಾಯಣಃ ದ್ಯಾವಾ ಪೃಥಿವ್ಯಸ್ತನಾರಾಯಣಃ ಕಾಲಸ್ತನಾರಾಯಣಃ ದಿಶಸ್ತನಾರಾಯಣಃ ಊರ್ಧ್ವಸ್ತನಾರಾಯಣಃ ಅಂತರ್ಬಹಿಸ್ತನಾರಾಯಣಃ ನಾರಾಯಣಗೆ ವೇದಕಂ ಸರ್ವಂ ಯದ್ಭೂತಂ ಯಚ್ಚ ಭವ್ಯಂ ನಿಷ್ಕಲೋ ನಿರಂಜನೋ ನಿರ್ವಿಕಲ್ಪತಿರಾಖ್ಯಾತ ಶುದ್ಧದೇವ ಏಕೋ ನಾರಾಯಣಃ ಅದ್ವಿತೀಯೋಸ್ತಿ ಕಶ್ಚಿತ್ತೇವಂ ವೇದ ಸ ವಿಷ್ಣುರೇವ ಭವತಿ ಓಮಿತ್ಯಗ್ರೆ ವ್ಯಾಹರೇತ್ ನಮ ಇತಿ ಪಶ್ಚಾತ್ ನಾರಾಯಣಾಘೇ ಅತ್ಯುತ್ಪರಿಷ್ಟಾತ್ ಓಮಿತ್ಯೇಕಾಕ್ಷರಂ ನಮ ಇತಿ ದ್ವೇ ಅಕ್ಷರೇ ನಾರಾಯಣಾಘೇತಿ ಪಂಚಾಕ್ಷರಾಣಿ ಏತದ್ವೈ ನಾರಾಯಣ ಅಷ್ಟಾಕ್ಷರಂ ಪದಂ ಯೋಹ ವೈ ನಾರಾಯಣಷ್ಟಾಕ್ಷರಂ ಪದಮಧ್ಯೇತಿ ಅನಪಭ್ರಮ ಸರ್ವಮಾಯುರೇತಿ ವಿಂದತೆ ಪ್ರಾಜಾಪತ್ಯಕಂ ರಾಯ ಸೋಷ್ಪಂ ಗೌಪತ್ಯಂ ತಥೋ ಮೃತತ್ತಮಸ್ತುತೆ ಇತಿ एव गम्भेद प्रत्यगानन्दं प्रणवस्वरूपम् अकारबकारमकारितानेकदा समवर्तते ततोमिति यमुक्तामुच्यते योगे जन्म संसारवन्दनात् ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठं भूतलोकं गमिष्यति तदिदं परं पुण्डरीकं विज्ञानगरं तस्मात् ब्रह्मण्यो देवकीपुत्रो ब्रह्मण्यमधुसूदनः सर्वभूतस्थमेकं नारायणं कारणरूपमकारपरब्रह्ममेतद्धतर्वशेषो ज्योतिते रातरधीह्यानो रात्रे कृतं पापं नाशयति सायमधीह्यानो दिवस संकृतं पापं नाशयति माध्यान्तिनमादित्याविमुखो अधीयानः पंचपातकोपापातकाः प्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण साज्यमवाप्नोति एवं वेद इत्युपनिषत् ओम हिरण्यवर्णां हरणीं सुवर्णचतुरां चन्द्रां हिरण्मकीं लक्ष्मी जातवेदो महावः तां वावः जातवेदो लक्ष्मीः परपगामिनी यस्यां हिरण्यं विन्ध्येयं गामश्वं पुरुषानहम् अश्वपूर्वार्धमध्यामस्ति नादप्रबोधिनीं इयं देवी पवक्वहे शीर्वां देवीं धिषताहं तां सोऽस्मिता हिरण्यप्राकारमाद्यां चलन्ति तृप्तां तर्पयन्ति पद्मे शतं पद्मवर्णं तां विहोपत्पय श्रियं चन्द्रां प्रवासामि सदा चलन्तीं श्रियं लोके देवदष्टहमताराहं तां पद्मनेघिं शरणमहं प्रपद्ये लक्ष्मीर्भे नश्यतां तावृणे आदित्यवर्णे तपसोदितातो वनस्पतिस्तवृक्षोतबिल्वः तस्यः फलानि तपसार्दन्तुः माजान्तरायास्तपायाः लक्ष्मीः उपयतु मां देवसगकीर्तिस्तमणिनः सह प्रातर्भूतोऽस्मि राष्ट्रे स्वं कीर्तिवृद्धिं ददातु मे च्युत्तिपासामलं ज्येष्ठां लक्ष्मीं नाशयाम्यहम् आभूतिमसमृद्धिं च सर्वां निरडतमे गृहात् दन्तद्वारां दुरादर्शामित्तपुष्टाङ्कर्षिणीः ईश्वरीकं सर्वभूतानां तामिहोपत्वय श्रियं मनसः काममाकोतिं वाचत्सत्त्वमशीमहि पशूनां रूपमन्यस्य महि शीर्षेषदामिषः कर्दमेन प्रजाभूतमयि सम्भवकर्दमः निजं वासे मे कुले मातरं पद्ममानुढीं आपसन्दसिद्धार्चक्लैतवसमे गृहे निशदेवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं पष्टिं पिङ्गला पद्ममानुढीं चन्द्रां हिरण्मकीं लक्ष्मी जातवेदो महावः आर्द्राम्यकरणीं मस्तिं सुवर्णां हेममारुणीं सूर्यां हिरण्मकीं लक्ष्मी जातवेदो महावः तां मावः जातवेदो लक्ष्मीः वनभगामिनी यस्यां हिरण्यं विन्ध्येयं प्रभूतं गावोदाश्वोश्वानविन्ध्येयन् पुरुषानहमिस्तुते बृहितो भूत्वाः जुहुयादाजाग्नमन्वहं श्रियः पञ्चदशच्चञ्च श्रीकावा सततं जपेत् पद्मारुणे पद्मपूरो पद्माक्षी पद्मसम्भवे तुम्भावतस्य पद्माक्षीः येन सौख्यं लभाम्यहम् अश्वदायी च गोदाय धनदाय महाधने धनं मेष्टां देवे सर्वकामाच देहि मे पद्मारुणे पद्मये पद्मपत्रे पद्मप्रिये पद्मधराताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादबद्धं मयि सन्निधत्वः पुत्रः पौत्रः धनं धान्यं मस्तश्वाद्गवेरताम् ಅದು ಕಾಲ ಇದು ಸರ್ ಆ ಕಡೆ ಪ್ರಜಾನಂ ಭವಸಿ ಮಾತಾ ಆಯುಷ್ಮಂತಂ ಕರೋತಮ ಧನಮಗ್ನಿರ್ಧನಂ ಭಾಷುರ್ಧನಂ ಸೂರ್ಯೋಧನಂ ವಸುಃ ಧನಮಿಂದ್ರೋ ಬೃಹಸ್ಪತಿವರ್ಣಂ ಧನಮಸ್ತತೆ ವೈನತೇಯ ಸೋಭಂ ಪಿಬವೃತ್ರಾಃ ಸೋಮಂ ಧನಸ್ಯ ಸೋಮಿನೋ ಭಕ್ಷ್ಯಂ ದದಾತ ಸೋಮಿನೀಃ ಲಕ್ರೋದೋ ನ ಚ ಮಾಸರ್ಯಂ ನ ಲೋಭೋ ನಾಶಭಾಮತಿಃ ಭವಂತೆ ಗತ ಪುಣ್ಯಾನಾಹಂ ಭಕ್ತಾನಾಹಂ ಸೈಸೋಃ ಪಂಚಪೇ ಸದಃ ವರ್ಷಂತತೆ ವಿಮಾಪರಿದಿಭೋ ಅಭ್ರಸ್ಸವಿತಃ ರೋಹಾಂತ ಸರ್ವಬೀಜಾನವಃ ಬ್ರಹ್ಮದ್ವಿಷೋಜಹೇ ಯಾಸಾ ಪದ್ಮಾಸನಸ್ತಾ ವಿಪುಲಕಟಿತಡೀ ಪದ್ಮಪತ್ರಾತಾಕ್ಷಿ ಗಂಭೀರಾವರ್ತನಾಭಿ जनभरणवितां शुभ्रवस्तोत्तरीयः लक्ष्मी दिव्यगजेन्द्रे वणिगणकजते सापिताघे मुकुम्भेरित्यं सा पद्महस्ताः मम सुदगृहे सर्वमाङ्गल्ययुक्ताः लक्ष्मीं क्षीरसमुद्रनाथनयं श्रीरङ्गदामेश्वरीं नासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरं श्रीवन्वन्दकटाक्षरब्रह्मेण गङ्गाधरं तां त्रैलोक्यकुटुम्बिनीं सरसिदं वन्दे मुकुन्दप्रियां सिद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वतीः श्रीलक्ष्मीवरलक्ष्मी च प्रसन्ना भव सर्वदः पराङ्कुशोपाशवभीति मुद्रां करैर्वहन्तीं कमलासनस्तां
तां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमाद्यां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्यशुभे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते सरस्वतीनन्दके सरोजहस्ते धवलतरांशुगन्धमालशोभे भगवती हरिवल्लभे मनोघ्ने त्रिभुवनभूतिकरे प्रसीदमख्यां विष्णुपत्नीं क्षमा देवीं माधवीं माधवप्रियां विष्णुप्रियसखीं देवीं नमाम्यच्युतवल्लभां महादेवे च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् हे वर्चस्वमायुष्यमारोग्यमावेदत्पावानमहि ते धनं धान्यं पशुं बहुपुत्रलाभं ऋतसंवत्सरं दीर्घमायुरुणारोगारिदार्द्रः पापाक्षुद्धपवृत्यवः भया शोकमनस्तापनश्यन्त मम सर्वतः ऋग्यजातश्रियनिर्याजः स्वयं भजोः चरित्रभ्यो ददाति वसानवृदत्तमायन् वपन्ति सत्ता समिता विदद्दोषियम् एवेनं तस्यमाददाति सन्ततं प्रजावषट्कर्तं सन्तत्ते सन्धीयते प्रजया पशुभिर्येवं वेद महादेवे च विद्महे विष्णुपत्नी श्रीरन्नो लक्ष्मीः प्रचोदयात् ॐ अहं रुद्रेः बिर्वसो विस्तरामि हवादित्यैर्दविश्वदेवैः अहं मित्राः वर्णो भावी वर्म्यहमिन्द्राग्न्यहमश्विनो वः अहं सोमवाहनसं विवर्म्यहं तष्टारामतपोषणं भगम् अहं ददामि द्रवीणं हविष्मतसुप्राभे हे यजमानाय सन्भते अहं राष्ट्रे सङ्गमने वसूनां चिकितश प्रथमयज्ञयाः तां महदेवव्याददुः पुरुत्राः भूरिस्तात्राः भूर्याः वेशयन्ते अजासोऽन्नवत्तिः विपश्यति यः प्राणीते इगें शृणोत्युक्तं मामन्तवो मातवक्ष्यन्ति हृदिस्रोतस्वद्दिवन्ते वदामि अहमेव सैमिदं वदामि दिष्टं देवेभिरुतमानुषेभिः यं कामगेतन्तमग्धं कणोवीतं ब्रह्माणं तमशिं तमसो वेदाहम् अहं रुद्रादिनातु नोमि ब्रह्मद्विषे शरवे हन्तबाहो अहं जनाय समुदं कणोम्यहं द्यावा पृथिवी आविवेशः अहं शोभे पितरमस्य मूर्धन् मम योनिरस्वान्तः समुद्रे ततो विधिष्टे भुवनान् विश्वतां हुन्दं वर्ष्पणोपस्मशामि अहमेव मातिमप्रभाम्या रमामाण भुवनान् विश्वाः परो दिवापरा येन पृथिवी तावतिः मखिनाः सम्भवः बडित्तादद्भवशेदागी दर्शनं देवस्य वर्गसहासो यतो जनिः यदि बुपक्परते साधते मतिरुतस्ततेन अनयन्तसश्रुतः प्रक्षोभपुः पितुमान् नित्य आशिहे तृतीयमा सप्तसेभासो मातृषु तृतीयमस्य वृषभस्य दोहसे दशप्रमतिं जनयन्त योषाणः निर्यतिं बुधान्मैषस्य वर्पसा ईशानासशवसा क्रन्तसूरयः यदि मनुप्रतिभो मध्वा आदवे गुहासन्तं मातरिश्वामतायते प्रयत्पितुः परधान्यते पर्या प्रक्षुतोः वीरोधोदं सौरोहतिः उपायदर्शनजन्मजन्मद आदिद्दविष्टो अभवद्गणासचिः आदिन्मात्रो रावे सद्यस्वासचरहिं सभानावुर्विजावेवावृधे अनियत्पूर्वा अरुहस्तनः जुवो निवसेष्वपरा सोधावते यस्ते हे मन्यो वीरद्भद्रसायकः सह भोजा पश्यते विश्वामानशक साक्षामदा सवारिं त्वयाः गिज सहस्कृतेन सहसा सहस्वत मन्नुरिन्द्रोः मन्नुरेवासदेवो मन्नुर्भूता वरुणो जातवेहेदाः मन्युं विशागीडते मानुशीर्याः वागिनोः मन्योतपासा सदोषाः अभिः मन्योतपसस्तवेः यातपासा युजा विजाय शत्रोहन्ध अमित्रः वृत्रः तस्यः च विश्वावसोऽन्य भारात्मं नः त्वं हि मन्यो अभिभूत्योजाः विजम्बर्भामोः अभिभातिशाः विश्वदर्शने सहोरि सहाः बानो स्वास्मोजः प्रधानासुदेः अवागसन्नपरेतो अस्मि तव कृत्वाः तबिषस्त प्रचेतः तं त्वाः मन्यो अक्रतज्जहेडाहं स्वातनोर्भारदेया आजमेः अजन्तेः अस्मपद्मैहर्वाङ्ग राधिचीनः साहुरे विश्वदायः मन्योः वज्रन्नन्नपिवामावृत्सहनावतस्सूरतपोहद्यापे अभिप्रेहि दक्षिणतो भावमेधाः वृत्राणि शङ्गनावभूरि जुहोमीते तरुणं मद्धो अग्रापबाबूपांशप्रातमप्पिवाभ त्वयाः मन्यो सरतामारजन्तो हर्षाबाणासो दुषितामारत्वः दिग्मेशाबायोदा संशिशानः अभिप्रयन्तु नरोः अग्निः रोहोपाः अग्निरेव मन्योदशितः साहस्वसेनारित्यः साहुरे भूतगेगेधि हत्वा यशत्रुं विभाजस्व वेदवोचो विमाहारो विमृतोः दस्वः सहस्वमन्यविभातिमस्मे रजन् भृणन् पामुणन् पे शत्रोहन् उग्रन्ते हे पाचो नन्भारो रुद्रे वशी वशं नैस एकजत्वम् एकोः बहो नामासि वन्यपीडितो विषं विधगे संशेषादियकृत्तरग्भजाः युजाभजं धिमन्तं घोषं विजयाय कृण्वहे विजयशक्रदिन्द्रायुमानभ्रभोः अस्माकं मन्यो अधिपावावेह ऋयन्ते राम साहुरे गृणैव सेविद्वातमुत्संविता बभूत अभूत्याः सहजभद्रसायकः सहोः विवर्ष विभूतमुत्तारं कृत्वाः नो सहमेः दिरि महाधनस्य पुरुहूत संसृजे संसृष्टं धनापभयं समाकृतमस्मभ्यं दत्तापुरणस्य मन्योः विजन्मदाः न वृदाय शत्रावः पराजितासो अपनिराजन्त
वान्तस्मान् परभूतवैरिबलवन्मातङ्गमाध्योद्गडः कुम्भोचाद्रिविपाटनादिकवटु प्रत्येकवज्राहिताः श्रीमत्कण्ठीरवस्यः प्रददसुनकराधारितारादिदूरः प्रद्वत्सद्वादशान्तः प्रभितितमनसा भावितान्नाकिवृन्दैः लक्ष्मीकान्तः विकलयन्नैवे सुस्तेशमं पश्चामुत्तमवस्तुधूरतरतोपास्तं रसो ज्योष्टमः यद्रोषोत्करदक्षिणेत्रकुटिलः प्रान्तोत्तिहिताग्नेश्वरत् तद्योतोपम विस्फुलिङ्गवसितः ब्रह्मेश चक्रोत्करः ओम शंचमे वयस्तमे प्रियंचमे अनुकामस्तमे कामस्तमे सौमनसस्तमे अध्रंचमे श्रेयहस्तमे वस्तस्तमे शस्तमे भगस्तमे द्रविणंचमे यंताचमे धर्ताचमे क्षेहस्तमे तदिस्तमे विश्वंचमे महच्चमे संभिच्चमे ज्ञात्रंचमे सोस्तमे प्रसोस्तमे क्षीरंचमे रेयस्तमार्तंचमे अमृतंचमे यक्षंचमे नामयच्चमे जीवातुस्तमे दीर्घायत्वंचमे नमित्रंचमे भयंचमे सुगंचमे शेरंचमे सोषाचमे सुजनंचमे आतो नगिन्द्रक्षमन्तं चित्तं ग्रामं संकृपाय महास्ति दक्षिणेन विद्वा हित्वा तु विकोर्भं तु विदेहस्तं तु विमगं तु विमात्रमोभिनगित्वा शूरदेवानः अर्ताः सोदिस्सन्ततं भीमं नगाभारयन्तयेतो निन्द्रं समावेशानं वस्वस्वराज्यं नरादसामर्दिशन्नः प्रस्तोषादपगाशत्रवत्सामगीयमानाः अभिरादशाजुगरत आनो वरदक्षिणा विसभ्येन पमृषः इन्द्रमानो वसो निर्भाग उपक्रमस्वावर बने हाके उपक्रमस्वावरदशता दृष्टा जनानाहम् अदाः शुश्चरस्तवेदः इन्द्राः यमनुते अस्ति वाजो विप्रेभिः सनित्वा स्वामिसं सनिः सद्योजवस्ते वाजास्पभ्यं विश्वश्चन्द्रः वसे समक्षोचरन्ते गणानाहन्त्वा गणपतिगं वामहे कविं कवीनः उपवस्रवस्तवं ज्येष्ठराजं ब्रह्मणस्पद आनस्रन्भन्नोतिभिः श्रीरसाधनं शिशिहीतगणपति गणेशत्वामाह भुर्विप्रथमं कवीनः दरुते तत्क्रियते किञ्चनारे महावर्कं मगवञ्चित्तमर्च अभिज्ञानो भगवन्नादमानस्तके बोधि वसुपते सकीना रणं कृते रणकृत्सुष्मक्तेः चिताबजाराघे अस्मान् ओमतः सम्ब परमेश्वर मृत्युञ्जयस्वादिविद्यमानस्य सकुटुम्बानां सपरिभासमिताङ्घ रुद्राभिषेकपरिपूर्णपूर्वकः फलपञ्चामृताभिषेकस्नानं समर्पयामि ओम शान्तिः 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 शंचमे वयस्तमे प्रियंचमे अनुकामस्तमे कामस्तमे सौमनसस्तमे भद्रंचमे श्रेयहस्तमे वस्तस्तमे सस्तमे भगस्तमे द्रविणंचमे यंताचमे धर्ताचमे क्षेमस्तमे तदिस्तमे विश्वंचमे महच्चमे संभिच्चमे ज्ञात्रंचमे सोस्तमे प्रसोस्तमे क्षीरंचमे लयस्तमार्तंचमे मृतंचमे यक्षंचमे नामयच्चमे जीवातुस्तमे दीर्घायत्वंचमे नमित्रंचमे भयंचमे सुगंचमे शेनंचमे सोषाचमे सुदिनंचमे ऊर्चमे सुनताचमे पयस्तमे रसस्तमे कृतंचमे वधुचमे सग्धिस्तमे सपीतिस्तमे ऋषिस्तमे वृष्टिस्तमे चैत्रंचमोद्भ्यंचमे रयस्तमे रागस्तमे पुष्टंचमे पुष्टिस्तमे विभुचमे प्रभुचमे भौचमे भोजस्तमे पूर्णंचमे पूर्णतरंचमे क्षितिस्तमे कूजावास्तमे अन्नंचमे क्षच्चमे व्रीहयच्चमे यवाहस्तमे मासाहस्तमे तिनाहस्तमे बुद्गाहस्तमे कल्वाहस्तमे गोधूमास्तमे उसरास्तमे प्रियगवस्तमे अणवस्तमे श्यामाकास्तमे दीवारास्तमे अश्वाचमे मृतिकाचमे गिरियस्तमे पर्वतास्तमे सिकतास्तमे वनस्पतिस्तमे हिरण्यंचमे आयस्तमे शीसंचमे द्रपुस्तमे शामंचमे लोहंचमे अग्निस्तमापस्तमे वीरदस्तमौषधस्तमे कृष्टपच्चंचमे आकृष्टपच्चंचमे राम्यास्तमे वशवर्णासघ्नेन कल्पन्त वित्तंचमे वित्तिस्तमे भूतंचमे भूतिस्तमे वसचमे वसतिस्तमे कर्मचमे शक्तिस्तमे अर्थस्तमे गेमस्तम यतिस्तमे गतिस्तमे अग्निस्तमगिन्द्रस्तमे सोमस्तम इंद्रस्तमे सविताचमिन्द्रस्तमे सरस्वती चमिन्द्रस्तमे भूषाचमिन्द्रस्तमे बृहस्पतिस्तमे इंद्रस्तमे मित्रस्तमे इंद्रस्तमे वरुणस्तमे इंद्रस्तमे तुष्टातमिन्द्रस्तमे धाताचमिन्द्रस्तमे विष्णुस्तमे इंद्रस्तमे अश्विनोचमिन्द्रस्तमे मरुतस्तमिन्द्रस्तमे विश्वे चमे देवेन्द्रस्तमे पृथिवी चमिन्द्रस्तमन्तरिक्षंचमिन्द्रस्तमे दिशस्तमे इंद्रस्तमे मूर्धाचमिन्द्रस्तमे प्रजापतिस्तमे इंद्रस्तमे अगम षष्टमे रश्मिस्तमे अदाभ्यस्तमे अधिपतिस्तमुपागम सस्तमन्तर्यामस्तमे ऐन्द्रावायुवस्तमे मैत्रावरुणस्तमे अश्विनस्तमे प्रतिप्रस्थानस्तमे शुक्रस्तमे मन्तेचमे अग्रयणस्तमे विश्वदेवस्तमे ध्रुवस्तमे वैश्वानरस्तमे ऋतुग्राजास्तमे अतिग्राजास्तमे इन्द्राग्रस्तमे विश्वदेवस्तमे मरुत्वतीयास्तमे वागेन्द्रस्तमे आदित्यस्तमे सावित्रस्तमे सारस्वतस्तमे पौष्णिमस्तमे हक्र आर्योधनस्तमे इद्भस्तमे बर्हिस्तमे वेदिस्तमे तस्याचमे धुतस्तमे चमसास्तमे रावणस्तमे सर्वाच्चो परमाचमादि चमणे चमे द्रोणकलशस्तमे वायुभ्यार्जमे पूतभृच्छवदवनीयस्तमे अग्नेद्रञ्चमे हृदानञ्चमे ग्रहास्तमे तदस्तमे पुरोडाशाहस्तवचतास्तमे औरतस्तमे स्वगाकारस्तमे अग्निस्तमे कर्मस्तमे अर्कस्तमे सूर्यस्तमे प्राणस्तमे श्वमेधस्तमे पृथिवीचमे अदितिस्तमे दिदिस्तमे धोस्तमे शक्वरीरङ्गुलज यज्ञेन कल्पन्तामृष्टमे सामचमे सोमस्तमे दस्तमे दीक्षातमे तपस्तमार्दस्तमे
ऋतं च महोरात्रयोः भ्रष्टाः बृहदतन्त्रे च मेघ्यन कल्पेत गर्भाच्च मे वत्साच्च मे त्रविच्च मे त्रवी च मे दित्यो वाच्च मे दित्यो हे च मे पंचाभि च मे त्रिवत्सच्च मे त्रिवत्सा च मे तुर्या वाच्च मे तुर्यो हे च मे षष्ठा वाच मे षष्ठो हे च मोक्षा च मे वशा च मे वर्षवच्च मे वहच्च मे अन्वडान् च मे देनिस्समारघ्यन कल्पतां प्राणो यज्ञन कल्पतां पानो यज्ञन कल्पतां व्यानो यज्ञन कल्पतां श्रोत्रं यज्ञन कल्पतां चक्षुर्यज्ञन कल्पतां मनो यज्ञन कल्पतां वाग्यज्ञन कल्पतामात्मा यज्ञो यज्ञन कल्पतां एकाचमे तस्तस्तमे पञ्चचमे सप्तचमे नवचमे एकादशतमे त्रयोदशतमे पञ्चदशतमे सप्तदशतमे नवदशतमे एकविंशतिस्तमे त्रयोविंशतिस्तमे पञ्चविंशतिस्तमे सप्तविंशतिस्तमे नवविंशतिस्तमे एकत्रिंशत्तमे त्रयस्त्रिंशत्तमे चतुरष्टमे अष्टोत्तमे द्वादशमे षोडशमे विंशतिस्तमे चतुर्विंशतिस्तमे अष्टाविंशतिस्तमे द्वात्रिंशत्तमे चत्वारिंशत्तमे चतुश्चत्वारिंशत्तमे अष्टाचत्वारिंशत्तमे द्वादश प्रथमास्थापितस्य कृतस्य शपश्च मूर्धा शपश्च्याचात्यायानास्त्यन्तस्य बोनश्च बोनश्चाधिपतिस्तः इडा देवा पूर्वनिर्घ्नेर्वस्वतरक्तावधारे शंशद्वे विश्वे देव सोक्तमाच पृथिवे मातरमाहे कंसैः मधुमनिष्ये मदधनिष्ये मदवक्षामि मदवदिष्यामि मधुमतिं देवेभ्यो वाचामुद्रासिकं दृष्टो शेषाणां मनुष्येभ्यस्तं मा देव आबन्तशो बाहे पितरो न वदन्तुः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेराति भवे भवस्वमान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमो कानाय नमो कलविकर्णाय नमो फलविकर्णाय नमो भराय नमो भरप्रमतनाय नमो सर्वभूतहदमनाय नमो नन्भनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरातरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते स्वरुद्धरूपेभ्यः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदाशिवं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय एकाग्निकाराय काराग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ओम शंभवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकाराय काराग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नामोरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नामोरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नामोरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् सांब परमेश्वर मृत्युञ्जय स्वामिदेवताभ्यो नमः फलपञ्चामृताभिषेक समेतः एकवारोः रुद्राभिषेकस्नानं सम्पूर्णं श्रीकृष्णार्पणमस्तु। ओम शान्तिः शान्तिः शान्तिः। क्षुत्रभ्यः संग्रहेतृभ्यस्तमो नमो नमस्तेक्षभ्योर्धकारेभ्यस्तमो नमो नमः कुलालेभ्यः कर्मारेभ्यस्तमो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यस्तमो नमो नमः यशकृद्बोधन्भाकृद्भ्यस्तमो नमो नमः प्रगयभ्यशनिभ्यस्तमो नमो नमः शुभ्यः शपतिभ्यस्तमो नमः नमोः भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दने च विप्तकेशाय च नमः सहस्राक्षाय च यथा धन्वरे च नमः गिरीशाय च विविष्टाय च नमः वीरिष्टमाय ते च मते च नृस्वा च भावना च नमः बृहते च वर्षे च नमर्धा च संवृद्धने च नमः ग्रिया च प्रथमा च नमः आशवे चाजरा च नमः शीघ्रिया च शीघ्रा च नमः ऊर्म्या गचा वस्वन्या च नमः स्तोत्रस्या च दीपा च नमोः ज्येष्ठाय च कनिष्ठा च नमः पूर्वजा च परजा च नमः मध्यमा च अपकल्पा च नमः जगन्ध्या च बुद्धिन्या च नमः सौभ्या च ऋतसर्या च नमः याम्या च क्षेम्या च नमः ऊर्वर्या च कल्या च नमः लोक्या च वस्वन्या च नमः कक्षा च नमः श्रवाय च प्रतिश्रवा च नमः अशुषेनाय च सुरदा च नमः शूरा च विन्दिते च नमः वर्मणे च वरोतने च नमः विल्वने च कवचने च नमः श्रुताय च तदसेनाय च नमोः दन्तव्याः च हरन्या च नमः दृष्टवे च बम्रशा च नमः दोता च प्रहिता च मृषङ्गिणेः चेषिमते च नमस्तिक्षे च चैवे चागदने च नमः स्वागदाय च ऋतन्वने च नमः स्तुत्या च पत्या च नमः ताट्या च नीप्या च नमः सोध्या सरस्या च नमः नाध्या च वैशन्त्या च नमः गोप्या च भट्ट्या च नमः वर्षा च वर्षा च मेघ्या च विद्युत्का च नमः ईद्रिया च तप्या च नमः वाद्या च रेश्म्या च वास्तव्याय च वास्तुपा च नमः सोमाय च रुद्राय नमः स्ताम्रा च रुणाय नमः संघा च पशुपतये च नमुग्रा च भीमा च नमः अग्रे वदा च दूरे वदा च महन्त्रे च नियसे च वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्करा च महेस्करा च नमः शिवा च शिवतना च नमः स्थीर्या च कूल्या च नमः भार्या च चावर्या च नमः वृतरणा च उत्तरणा च नमः आतर्या च नद्या च नमः शुष्पातगेन्ध्या च नमः सिकत्या च प्रवाहया च नमः हिरण्या च प्रपत्या च नमः अग्निकं शिलाक्षेना च नमः कपर्दने च परस्ते च नमः
गोष्ठादगरेहाश्रमः स्वल्पादगेहाश्रमः काट्याजगवरेष्ठाश्रमः हृदय्याचरमेष्माश्रमः भागं सभ्यागच यजस्याश्रमः शुष्काधरित्याश्रमः लोप्यागचो लोप्याश्रमः ऊर्मादसौर्वाश्रमः पर्णाच पर्णसिद्ध्याश्रमः भगुरुबाणाच विघ्नते च नमो अक्किदते च प्रक्किदते च नमो भगरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्मत्केभ्यो नमः दरितेभ्यो नमः आमीवत्केभ्यः तापे अन्धसस्पदे दरिद्रन्नीलो तेषां पुरुषाणमेषान् अशो नामार्भेर्भारो मयेषां किं च नामतो जाते रुद्रः शिवातनो शिवा विश्वाह भेषजीः शिवा रुद्रस्य भेषतयानो बडजीवसेः यमागं रुद्धातपसे कपर्दिने क्षेद्भेराय प्रवरामहे मतिं यथा नश्यमसद्धिपदे जतस्पदे विश्वं पुष्टं ग्रामे अस्मिन्नातनं मृणानो रुद्धोदनवेस्कते क्षेद्भेराय नमसा विदेवदच्चञ्चयोस्य मनराजे पिता दश्यामतो रुद्धप्रणीतो मानो महन्तमतमानोर्भकं हानवक्षन्तमतमानवक्षेतं मानो बदिहि पितरं मोतमातरं प्रियामानस्तनभोरुद्धरीर्षः मानस्तोके तनखे माना आविषे मानो गोषमानो अश्वे श्रीर्ष वीरान् मानो रुद्राभागतरविश्वन्तो नमसा विदेवतारात्ते गोग्नितपरुषग्ने क्षेद्भेरागसुमनमस्मेते अस्तुः रक्षा च नोदिचादे बब्रूहिता शर्मा यच्चद्युवर्याः स्तुहि सुतं गत्रतमिवानं मृगन्नपीपमहत्वमग्नं मृडाजऋत्वे रुद्रसमानो अन्यन्ते अस्मिन् पन्तसेनाः वर्णो रुद्रस्य हेतुवणत्वपरत्वेषस्सुर्मद्रगायोः अवस्थिरामगबद्वस्तमिद्वस्तोकान्तनयामृडय ईरिष्टमा शिवतमा शिवो न सुमनावमः परमे वृक्षः आयुधन्निदाग्वसानाचलविनाकं बिभ्रदागः विकिरिताविलोचनमस्तेऽस्तु भगवः यास्ते सहस्रगम्येतयो अन्यस्वन्योपन्तत्वाः सहस्राणि सा सुधा बाहोस्तवेते यतासामीशानो भगवः पराचिनः मुखाकृतिः सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागं सहस्र विदन्वदन् बातन्वसे अस्मिन् हन्तर्णवे अन्तरिक्षे भवादेः नीलग्रीवाशतिकण्ठा शर्वादक्षमाचराः नीलग्रीवाशतिकण्ठादिवकं रुद्रा उपस्थिताः ये वृक्षे सस्पिञ्जराः नीलग्रीवाविलोतः ये भूतानामधिपतयो विसिकाचकपर्दिनः ये अन्येषु विविदध्यन्ते पात्रेषु विपतो जनान् ये पतापतिरक्षिः ऐलभृदाविदः ये तीर्थानि प्रचरन्ते सुखावन्तो निषङ्गिणः ये एतावन्तस्तभूयागं सस्तिदिशो रुद्धाविदस्तर तेषागं सहस्रविदन्वदन्मातन्वसे नमो रुद्रेभ्यो ज्ञपतिभ्यां अन्तरिक्षे दिवेशां वन्दं वातवर्षमिषवस्तेभ्यो दशा प्राचिद्दशा दक्षिणादशा प्रदित्यदशा देशिद्दशा स्वास्तेभ्यो नमस्ते नो वृयन्तते यन्विष्णो यत्सनद्वेषेः सम्भोजं विदामहे त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं भूर्वारकमेव बन्धः वृत्तोर्मुक्षीयमामृताः यो रुद्रो अग्नयाप्स्योषदेशो यो रुद्रो विश्वाभुवनाविवेश तस्मै रुद्राय नमोऽस्तु तमुष्टिः तदन्भाजो विश्वस्य क्षेति रोहिताय सपते वृक्षाणापतके नमो नमः मन्त्रिणे वाणिज कक्षाणापतके नमो नमः भवन्तके पारिवस्वत औषधीनापतके नमो नमः उच्चरे घोषायाक्रान्धैतिपतीनापतके नमो नमः तत्सहवीताय नापत सत्त्वानापतके नमः नमः सहमानागनिभ्यादनाभ्यादनीनापतके नमो नमः ककुवानिषङ्गिणेघे सेनानापतके नमो नमः निषङ्गिणेघे यशोदिमते तस्कराणापतके नमो नमः वञ्चते परिवञ्चते साजूनापतके नमो नमः ऋचेरवे परचरयानापतके नमो नमः श्रकाभिभ्यो जिगां सद्भ्यो पुष्टदापतके नमो नमो असिमद्भ्यो रक्तञ्चरद्भ्यः रक्तदानापतके नमो नमः विष्णेशने गिरिचराय कुलुंचानापतके नमो नमः यशुमद्भ्यो तन्भाविभ्यस्तभो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यस्तभो नमो नमः आयित्यद्भ्यो विशुद्धद्भ्यस्तभो नमो नमस्तद्भ्यो विद्यद्भ्यस्तभो नमो नमः आसीनेभ्यः शानेभ्यस्तभो नमो नमः सपद्भ्यो जाग्रद्भ्यस्तभो नमो नमस्तिष्ठद्भ्यो दावद्भ्यस्तभो नमो नमः सभाभ्यः समापतिभ्यस्तभो नमो नमः श्वेभ्यो अश्वपतिभ्यस्तभो नमः नमः अव्यादनेभ्यो विविदध्यन्तेभ्यस्तभो नमो नमः उगणाभ्यस्त्रगमतेभ्यस्तभो नमो नमः कृत्सेभ्यो कृत्सपतिभ्यस्तभो नमो नमः रातेभ्यो रातपतिभ्यस्तभो नमो नमः गणेभ्यो गणपतिभ्यस्तभो नमो नमः विरूपेभ्यो विश्वरूपे मागं रुद्रः पितो दक्षश्रुताः सहस्रसो वैशाखं हेडहेमहे असोजोपसर्पतिः नीलग्रीवविलोहितः उदैनं गोपादृशन्नः दृशन्नः दहार्यः उदैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवागसहस्राक्षाय मे ऋषेः अतो हे अस्य सत्त्वानो हन्तेभ्यो करन् नमः रमुञ्चतन्मनस्तमवयो रात्रियो च यास्तते हस्तजपः परातावगवोपः अवतत्यादनस्वगं सहस्राक्षः शतेषुधे ऋषीरशल्यानमकाशुभो न सुमनाववः विज्जन्दनुः कवर्धन विशल्यो बाणवागमतः आनेशन्न शेषमाभोरस्य निषङ्गतिः याते हेतरमेदष्टमहस्ते बभूहते धनुः ययास्मा विश्वतस्तमेक्षः परिभजः नमस्ते अस्त्वाः युधायानतदाय दृष्टमेः उभाभ्यामुतते नमो बाहुभ्यां तव तन्मने परिते तन्मन हेतरस्वान् वणक्त विश्वतः अतो या इषतिस्तवार्हे अस्मन्निदेगितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तमे
सस्तमे भगस्तमे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेहस्तमे ददिस्तमे विश्वञ्च मे महच्च मे संभिच्च मे ज्ञात्रञ्च मे सूस्तमे प्रसूस्तमे शीरञ्च मे रयस्तमार्तञ्च मे व्रतञ्च मे क्षञ्च मे नाम ह्यच्च मे जीवातुस्तमे दीर्घाय पञ्च मे नमित्रञ्च मे भजञ्च मे सुगञ्च मे शेरञ्च मे सोषा च मे सुदिनञ्च मे नमो भगवते रुद्राय नमस्ते रुद्रमन्यभवतो तेषवे नमः नमस्ते यस्तु तन्वने बाहुभ्यामुत ते नमः याता ईश शिवतमा शिवं बभूवते तनुः शिवा शरभ्या जातपतयानरुद्धं मृडय याते रुद्रशिवा तनूरघोरा पापकाशिनीः दयानस्तनवसन्तमया गिरिशन्ता विशाकशेः यामिषं गिरिशन्त यायस्य रुद्रो देवता एका गायत्री छन्दः त्रिस्तो नष्टवः तिस्तपङ्क्तयः सप्तानष्टबोधे जगत्तो परमे एष ऋषिः साम्ब सदाशिवो देवता भवानी शङ्कर प्रीत्यर्थे जपे विनियोगः अग्निहोत्रात्मने अङ्गुष्ठाभ्या नमः दशपोढमासात्मने तर्जनीभ्या नमः चातुर्मासात्मने मध्यमाभ्या नमः निरूढपशुबन्धात्मनामिकाभ्या नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्या नमः सर्वकृत्मात्मने करतलकरपृष्ठाभ्या नमः अग्निहोत्रात्मने हृदया नमः दशपूर्णमासात्मने शिरसे स्वाहा चातुर्मासात्मने शिखागे औषधे निरूढपशुबन्धात्मने कवचाय होम ज्योतिष्ठोमात्मने नेत्रत्रयाग औषधे सर्वकृत्मात्मनस्त्राहे पटभोर्भवस्वरोमिति दिग्बन्धः अतः ध्यानम् आपाताणनभस्थलात् भुवन ब्रह्माण्डमाविस्वर ज्योतिस्पाडिकलिङ्गमौलिविलसत्पूर्णेतु मातामृतैः अस्तोकापतवेकवेशमनिशं रुद्रानवाकाञ्चपन्ध्यागे दीप्सतसिद्धहे ध्रुवपदं विप्रो विषिञ्चेच्चिवं ब्रह्माण्डव्याप्तदेहवसित यमरचावासवाना भुजङ्गैः कण्ठे काराहकपर्धा कलित शशिकलासण्डकोदण्डहस्तः दक्षारुद्राक्षभूषाः रणतवयरा शाम्भवा मूर्तिवेदाः रुद्रास्तिरुद्रसुप्रकटितः विभवानप्रयजन् सौख्यं शुद्धस्फटिकसङ्काशं शुद्धः विद्याप्रदायकं शुद्धं पूर्णं चिदानन्दं सदाशिवहं भजे गणानाहं त्वा गणपतिकं भवामहे कविं कवीनामुपस्रवस्तवं ज्येष्ठराजं ब्रह्मणस्पद आनस्तृण्भन्नोतिभिः सीदसाधनं साते मतिरुतस्तदेन अनयन्त संस्कृतः प्रक्षोभितादित्यम सप्तसेवासो मातृशो तृतीयमस्य वृषभस्य दोहशैलशप्रमतिं जनयन्त योषाणः निर्यदेहिं बुधान्मैषस्य वर्पसा ईशानासशवसा क्रन्तसूरयः यदि निदान कार्ति ಮಾಡ್ತಾರೆ यदि मनुप्रदिवो मध्वा आदवे गुहासन्तं मातरिश्वा मदायते प्रयत्पितुः परमान्यते पर्यावृक्षदोः वीरोदोदं सौरोहतिः उभागिरस्य नशम्यदन्मत आदिद्दविष्टो अभवद्गणासजिः आदिन्मात्रो रामे सद्यस्वासजरहिंसवाना वृद्भयावेवावृधे अनियत्पूर्वारवत्सना जुवनिवसेश्वरा सोदावते श्रीमाता श्रीमहाराज्ञसेवत्सिंहासनेश्वरे शिदग्निकुण्डसम्भूतदेवकारसमुद्यत उद्यद्बाणसहस्राभचदुर्बाहुसमन्वितरागस्वरूपपाषाढक्रोधाकारां कुशोज्वल मनोरूपेक्षुकोदण्ड पञ्चतन्मात्रसायक विशारुणप्रभापूरामज्जब्रह्माण्डमण्डल चम्पकाशोकपुन्नागसौगन्धिकलसत्कच गुरुविन्दमणिश्रेणीकनत्कोटीरमण्डित अष्टमी ಒಂದ್ಸತೆಲ್ಲ ದೀಪ ನಿಂಗೆ ಕೈ ಮೇಲೆ ಹಿಡ್ಕೊಂಡ್ಬಿಡ್ರಿ ಓಂ ಬಳಿತ್ತಾದದ್ಭಭೂಷೇದಾಗಿ ದರ್ಶತಂ ಎಲ್ಲ ತಗೊಂಡ್ಬಿಡಿ ಸರ್ ಬಳಿತ್ತಾದದ್ಭಭುಷೇದಾಗಿ ದರ್ಶತಂ ದೇವಸ್ಯ ವರ್ಗ तमकेदाणिवे कुसुमप्रभ प्रकाक्षीमोखिनिमुख्या मृडानि मित्रोपणि नित्यतृप्ता भक्तनिधि नियन्त्रे निखिलेश्वर मैत्रा देवासनानभ्य महाप्रलय साक्षिणि पराशक्ति परानिष्ठा प्रज्ञारूपिणि माध्वीपराणसा मात्रा मातृका वर्णरूपिणि महाकैलासलय मृडाल मधुतोलतः महनीय दयामूर्ति महासाम्राज्यशालिनी आत्मविद्या महाविद्या सै विद्या कामसेवितः श्री षोडशाक्षर विद्या चकोडा कामकोटिक कटाक्ष किङ्करी भूता कमला कोटि सेवितः शिरस्थितः चन्द्रनिभ बालस्तेन्धादनुप्रभः हृदयस्तारवि प्रख्याति कोणान्तरदीपिक द्राक्षाणी दैत्यहन्त्री दक्षिणचन्द्रिक तरुणी तापसराध्यातनुमध्यातमोपः चिदिस्तद्वतलक्षार्थः चिदेकरसरूपिणी स्वात्मानन्दालवीभूता ब्रह्मध्यानन्दसन्ततिः परा प्रत्यक्षते रूपा पश्यन्ति परदेवता मध्यमा वैकरिरूपा भक्तमानसंसिक कामेश्वरः प्राणनाडीकृतघ्ना कामपूजितः शृङ्गारसम्पूर्णा ज्याजानन्दरस्थितः ओड्याणपीठनया बिन्दुमण्डलवासिनी रहो यागाक्रमाराध्यारहस्तर्पणतर्पितः सद्यप्रासादिनि विश्वसाक्षि साक्ष्यवर्जितः षडंग देवता षड्भुंड परिपूरित इत्तक्लिन्धा निरुपमा निर्वाण सुखदानि नित्यषोडशकारूपा श्रीकण्ठाब्द शरीरिणी प्रभावति प्रभारूपा प्रसिद्ध सर्वज्ञा शान्तकरुण समानादिकवर्जित सर्वशक्तिमये सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमये सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूप मनोर्भणे माघेश्वरी महादेवी महालक्ष्मी प्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्ता महाशक्ति महारतिः महाभोगा महेश्वर्या महावीर्या महाबल महाबुद्धिः महासिद्धि महायोगेश्वरेश्वरी महातंत्र महामंत्र महायंत्र महासौगन्धिकलसत्कच गुरुविन्दमणिश्रेणी कनत्
मत्कोटीरमण्डित अष्टमे चन्द्रविभ्राजादलिकस्थलशोभित मुखचन्द्रकलङ्काभामृगनाभिविशेषक वदनस्मरमाङ्गल्यग्रहतोरणचिल्लिका वक्त्रलक्ष्मी परिवाहचलन्धीनावलोचन नवचम्पकपुष्पाभानासा दण्डविराजित ताराकान्ते तिरस्कारे नासाभरणबासुर कदम्बमञ्जरी क्लप्ता कर्णपूरमनोहर ताटङ्कयुगलीभूता तपनोडुपमण्डल पद्मरागशिलादर्श परिभाविकपोलबोः नवविद्रुमबिम्बश्रीनक्खारिदनश्चद शुद्धविद्याकुराकार द्विजा पङ्क्तिद्वयोज्ज्वल कर्पूरपीठिकामोदा समाकर्षदिगन्तः निजसल्लापमाधुर्यविनिभत्सितकच्चविमन्दस्मितप्रभापूरा मज्जत्कामेशमानस अनाकलितसादृश्याचुभकश्रीविराजित कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धर कनकाङ्गदकेयूरा कमनीयभुजान्वितः रत्नग्रैवेयचिन्ताकलोला मुक्तापलन्वितः कामेश्वरः प्रेमरत्तामणि प्रतीपणस्तिनि ಇನ್ನೆಲ್ಲ ಇಟ್ಕೊಂಡಿರ್ತೀನಿ ಸರ್ ನಿಮಗೆ. ಎಲ್ಲಿ